सीतापदे राम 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 श्री राम नाम संकीर्तन की जय। गोपिका जीवन स्मरण गोविंद गोविंद। जय जानिकांत स्मरण जय जय राम राम। हर नम पार्वती पदे हर महादेव। सिद्धि विनायक स्वामी की जय। आंजनेय स्वामी की जय। सद्गुरु महाराज की जय। सकल साधु मंडली की जय। प्रहलाद नारद पराशर पुंडरीक व्यास अम्बरीश शुकशौनक भीष्मताल्प्यान् रुक्मांगद अर्जुन वसिष्ठ विभीषणादि पुण्यानिमान् परम भागवतान् स्मरामि। ओम नमो भगवते वासुदेवाय। ओम नमो भगवते वासुदेव। ओम नमो भगवते वासुदेवाय। ओम नमो नारायणाय। ओम नमो नारायणाय। ओम नमो नारायणाय। शुक्लां वरदं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। बाह्य सत्यस्मरण सह सर्वार्थानाम् उपक्रमे यम्नत्वा कृतकृत्या स्युः तं नमामि गजाननं। द्वारभिर्युक्ता चतुर्भिः स्फटिकमणिमयमक्षमालां तदा न हस्ते नैकेन पद्मं सितमपि सुखं पुस्तकं चापरेण भासा कुन्त्यन्त्र शङ्करस्फटिकमणिनिभा भासमान असमान सामे वाग्देव देव्यं निवसति वदने सर्वदा सुप्रसन्न। कूजन्तं राम रामेति मधुरं मधुराक्षरम् आरुह्य कविता शाकमन्ते वाल्मीकि कोकिलं। जन्मात्यस्य यदा अन्वयात्ते तदश्चात्तेषु अभिज्ञस्वराट्टे तेने ब्रह्म हृदय आदिकवये मुह्यन्ते यत्सुरयः तेजो वारि मृदां यदा विनिमयः यत्र त्रिसर्गो मृषा धाम्ना स्वेन सदा निरस्तकुहकं सत्यं परं धीमहि। धर्मप्रोजितकैतव अत्र परमो निर्मत्सराणां सदां वेद्यं वास्तवम् अत्र वस्तु शिवदं तापत्रय उन्मूलनं श्रीमद्भागवते महामुनिकृते किं वा परैरीश्वरः सत्यहृदय अवरुध्यते अत्र कृतिभिः शुश्रूषुभिस्तक्षणात् निगमकल्पतरोर्गलितं फलं सुगमुखाद अमृतद्रव संयुतं पिबद भागवतं रसम् आलिदं मुहुरहो रसिका भुवि भावुकाः यं प्रव्रजन्तम् अनुवेदम् अभेदकृत्यं त्वयिवायनो विरहगादर आजुहाव पुत्रेति तन्मयतया तरवोऽभिनेदुः तं सर्वबोधहृदयं मुनिम् आनतोऽस्मि यस्मानुभावम् अखिलश्रुतिसारम् एकम् अध्यात्मदीपम् अदितितिर्षदां तमोन्तं संसारिणां करुणया आह पुराणगुह्यं तं व्याससूनुम् उपयामि गुरुमुनिनां नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। कृष्णाय वासुदेवाय देवकी नन्दनाय च नन्दगोपकुमाराय गोविन्दाय नमो नमः। नमः पङ्कजनाभाय नमः पङ्कजमालिने नमः पङ्कजनेत्राय नमस्ते पङ्कजाङ्घ्रिये। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। नाम संकीर्तनं यस्य सर्वपापप्रणाशनं प्रणामो दुःखशमनः तं नमामि हरिं परं। गोपिका जीवनस्मरणं गोविन्द गोविन्द। ஸ்ரீபதியான சீதாராமனுடைய பூர்ண அனுகிரக விசேஷத்தினால் நடந்து வரக்கூடிய ஸ்ரவண யக்ஞத்தில் நம்ம ரெண்டாவது நாள் மூலபாராயணம் நேற்று முடித்தோம். இப்போ மூணாவது நாள் ஆரம்பம். 5வது ஸ்கந்தம் 15வது அத்தியாயத்திலிருந்து ஆரம்பம். சரி, இப்போ பாராயணம் பண்ணலாம். இது ஸ்ரீமத் பாகவதே பஞ்சமஸ்கந்தே அத 15 श्री सुगवाच भरतस्य आत्मज सुमतिर् नामाभिहितो यमुह वावः केचित् पाखण्डिन ऋषभ पदवीम् अनुवर्तमानं चाणार्य अहम् अवेद समां नादाम देवताम स्वमनीषया पापस्य कलहो कल्पयिष्यन्ति तस्मत् वृत्तसेनायां देवता अजिन्नाम पुत्र अभवत् अदा सुज्ञं तत्तनयो देवत्यम्नस्ततो तेनुवत्यां सतः परमेष्टि तस्य सुवर्चलायां प्रदिह उपजातः यह आत्मविद्याम् आख्याय स्वयं संसुप्तो महापुरुषम् अनुसस्मार प्रतिहत्य सुवर्चलायं प्रतिहत्य आसन् यज्ञ अघोविद सोणवः आसन् यज्ञाघोविद सोणव प्रतिहत्तुः स्तुत्यम् अजभूमान् आपजे निषादां भूम्नः ऋषिकुल्यायाम् उद्गीतस्ततः प्रस्तावो देवकुल्यायां प्रस्तावन्न नियुत्सायां ऋतये च आसित्य विभो तत्यां च प्रदूषेण तस्मान् नक्त आहुत्यां जज्ञे त्रिपुत्रो गयो आदिर्षि प्रवर उदारश्रवा अचायते साक्षात् भगवतो विष्णुर जगति रक्षिषया
गृहीतसत्त्वस्य कला आत्मवत् आदिलक्षणेन महापुरुषतां प्राप्तः। स वै स्वधर्मेण प्रजापालनपोषणप्रेरण उपलालन अनुशासन लक्षणेन इज्यादिना च भगवति महापुरुषे परावरे ब्रह्मणि सर्वात्मना अर्पित परमार्थ लक्षणेन ब्रह्मवित् चरण अनुसेवया आबादित भगवत् भक्ति योगेन च अभीष्टसः परिभावित अधिसुत्तम उपरदानात्म्य आत्मने स्वयं उपलभ्यमान ब्रह्मात्मानुपवो अभि निरभिमान एवावनिम् अजूगुपत् अस्त्यहं गादाम पाण्डवेय पुराविद उपगायन्ति गयं द्रवक्खः प्रदियामिति धर्मविर्यज्वाभिमानी भगवद्धर्मगोप्ता समागतश्री सदसस्पतिः सदाम सत्य भगवान्यो भगवत्कलामृते यमप्यचञ्चन पर्या मुदा सदिः सत्या शिशो दक्षकन्या सरिद्भिः यस्य प्रजानं दुहिहे दरा आशिषो निराशिषो गुणवत् सस्नुदोदः चन्द्रंस्य कामस्य यस्य कामन् दुधुर् आजहुर् अदो वलिं नृपः प्रत्यञ्चिता युधिधर्मेण विप्रः यथाशिषं षष्ठमंसं परेद्य यस्यात्परे भगवन् अत्परात्मा महोनि माद्यद्वरुसोपवीदे शत्रविषत् अचलभक्तियोग समर्पिते ज्याबलम् आजहार ज्याबलम् आजहार यत्प्रेरणात् बर्हिषि देवदिज्यङ्ग मनुष्यवीरुतृणम् आविरिञ्च्यात् प्रीयेत सत्यः सः विश्वजीवः प्रीतः स्वयं प्रीतिम् गयन्त्यां चित्रदः सुगतिर् अवरोधन इति त्रयः पुत्रः पबुवर चित्ररथा दूर्णायां सम्राटाजनिष्ठ पद उत्कलायं मरिचिर् बिन्दुमध्यं बिन्दुमान् उदपत्यद तस्मात् सरकायं मनुर्नाम अभवन् मधो सुमनसि वीरव्रतस्तदः भोजायां मन्दप्रमन्तु जज्ञादे मन्तुः सत्यायं बहुवणस्तदः दूषणायं तष्टाजनिष्ठ तष्टुर् विरोचनायां विरजस्यः शतचित्तप्रवरं वत्रशतं कन्याच्च विशुच्यां किल जातं तत्रायं श्लोकः प्रयव्रतं वंशमिमः विरजश्चरमोद्भवः अहोरत्यलं कीर्त्यः विष्णुः सुरगणं यथा इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां पंचमस्कन्धे प्रियव्रत वंशानुकीर्तनं नाम पंचदशाध्यायः। श्रीहरे नमः श्रीहरे नमः गोपिका जीवनस्मरण गोविंद गोविंद। अथ षोडशाध्यायः राजवाच भक्तस्त्वयः भूमण्डलायाम् अविशेषो यावदादित्यस्तपति तत्र चासो ज्योतिषं गणेशचन्द्रमा वा सः दृश्यते तत्रापि प्रियव्रतरथचरणफलिकादिः शब्दभिः शब्दसिन्धव उपक्लुप्ता यत एतस्यः शब्दत्वेव विशेष विकल्पस्त्वया भगवन् खलु सूचितम् एतदेव अखिलमहं माणुदः लक्षणतस्य सर्वं विजिज्ञासामपि भगवद्गुणमये स्थूलरूप आवेशितं मनः शकुने अभि सूक्ष्मतम आत्मज्योतिषे परे ब्रह्मणि भगवति वासुदेवाख्ये श्रमम् आवेशितं तदु ऐतत् गुरर्हस्य अनुवर्णयितुम् इति ऋषिर्वाच नवि महाराज भगवतो माया गुणविभूतेः काष्ठा मनसा वचसा वादिकन्तमलं विबुधायुषाभि पुरुषस्तस्मात् पादान्येनैव भूगोलकविशेषं नाम रूपमाणलक्षणतो व्याख्यास्याम यो वयं त्वेवः कमलः कमलकोश अप्यन्तरकोशो नीतयोजनविशालः समवर्तलो यदा पुष्करपत्रं यस्मिन् नववर्षाणि सहसायां अन्यष्टभिर्मर्यादगिरिभिः सुविभक्तानि भवन्ति येषां मध्ये इलावृतं नामप्यान्तरवर्षं यस्यः नामप्याम् अवस्थितः सर्वतः सौवर्ण कुलगिरिराजो मेरुतीवायाम् असमुन्नाः कर्णिकाभूतकपलयव कमलस्य मुत्तनि 30 सहस्रयोजनविदतो मूलः 16 तावदन्तर्भूम्यां प्रविष्टः उत्तरोत्तरे इलावृतं नीलस्वेदः शृङ्गवाणिति त्रयः रंजिक हिरण्मय गुरूणां वर्षाणां मर्यादाग्रयः प्राहा यदा उभयतः शारदावतयो 2 सहस्रप्रदव
एककश पूर्वस्मात् उत्तरो दशांशाधिकांशेन दैर्घ्य एव ह्रसन्ति। एवं दक्षिणेन इलावृतं निषदो हेमकूटो हिमालय इति प्राह यदा नीलादयो आयुधयोजनोत्सेद हरिवर्ष किं पुरुष भारतानां यदा संख्यं तदेव इलावृतम् अपरेण पूर्वेण च माल्यवत् कन्दमादन अनिल निषादयदो 3,000 प्रप्रददुः केदमालभद्रा स्वयोन् सीमानं विदधादे अन्तरो मेरुमन्तर सुपार्श्व कुमुद इत्यायुधयोजन विस्तारुण्णाः मेरो चतुर्दशम् अवष्टम्बगिरय उपक्लुप्ताः सदुष्वेदेषु चूतजम्बुग तम्बन्यक्रोध चत्वारः चूतजम्बु कदम्बन्यक्रोधश्चत्वारः पादवप्रवर पर्वतकेदव इवादि सहस्रयोजनाः तावत् वेदविदतय शतयोजन परिणाहाः रथश्चत्वार वयोमत्विक्षुरस मृष्टजल यदुपस्पर्शिन उपदेव गणा योगेश्वर्याणि स्वाभाविकानि परदर्शव धारयन्ति देव उद्यान अनिच्य भवन्ति चत्वारिरन्तनं चैत्ररथं वैप्राजिकं सर्वतोपत्रमिति येषु अमरपरिव्रडा सह सुरललना ललामयूधपदय उपदेव गणिरुपगीयमान महिमान किल विहरन्ति मन्त्रोत्संग एकादश शतयोजनोत्तुंग देवचूद शिरसो गिरिशिखरस्थूलानि बलानि अमृतकल्पानि वदन्ति तेषां विसृज्यमाणानाम् आदिमधुरसुरभि सुगन्ति बहुला अरुण रसदिना अरुणोदा नाम नदी मन्दरगिरि शिखरान् निपतन्ति पूर्वेण इलावृतम् उपप्लावयति यदुपजोषणात् भवान्या अनुचरीणां पुण्यजनवधूनाम् अवयवस्पर्श सुगन्धवादो रसयोजनं समन्तात् अनुवासयति एवं जम्बुबलानाम् अत्युच्च निपात विशीर्णानाम् अनस्ति प्रायाणाम् इवगाय निबाणम रसेन जम्बु नाम नदी मेरुमन्तर शिखरात् 5 योजनात् अवनितले निवदन्ति दक्षिणेन आत्मानं यावद् इलावृतम् उपस्यन्तयति तावत् उभयोरपि रोधसौर्या मृत्तिका तत्रस्नेन अणुविद्यमाना वायुवर्गसंयोगविभागेन सदा अमरलोक आवरणं जाम्बुनदं नाम सुवर्णं भवति यद्भाव विबुधादय सह युवतिभिर्मुकुटखड्ग कडिसूत्रात्य आवरणरूपेण खलु धारयन्ति यस्तु महाकदम्ब सुपार्श्वनिरूढो यास्तस्य कोडरेभ्यो विनिश्रुत पञ्जायाम् अपरिणाः पञ्चमधुतारा सुपार्श्व शिखरात् पतन्त्यो अपरेण आत्मानम् इलावृतम् अनुमोदयन्ति या युवयुञ्चानानां मुखनिर्वासितो वायुः समन्तशतयोजनम् अनुवासयति एवं कुमुदनिरूढ सदवल्सो नाम पदस्तस्य स्कन्धेभ्यो नीचीन अयोदधि मधुकृत पुडान्नाट्याम्बर शय्यासनाभरणातय सर्व एव कामदुका नदा कुमुद अक्रात् पतन्तस्तम् उत्तरेण इलावृतम् उपयोजयन्ति यानु उपजुषाणानां न कदाचिदपि प्रजानां बलिबलिदं क्लमस् वेददौर्गन्त्य जरामयं मृत्युशीतोष्ण वैवर्ण्यो उपसर्गादयस्ताव विविशेषा भवन्ति यावज्जीवं सुखं निरतिशयम् एव कुरंग कुरर कुसुम्ब वैगंग त्रिगुण शिशिर पतंग रुचक निषद श्रीनिवास कपिल संग वैदुर्य जारुति हंसर्षभ नागकालंजर नारदादयो विंशति गिरयो मेरो कर्णिकाय युवके सरभूता मूलदेशे परिद उपक्लुप्ताः जडरदेवकूडो मेरुं पूर्वेण 18 योजन सहस्रम् उदगायतौ 3,000 प्रदुतुङ्गौ भवतः एवम् अपरेण पवनपादियात्तो दक्षिणेन कैलासकरवीरो राहायता वेवम् उत्तरत त्रिशृङ्गं महराव अष्टभिर्येदैः
परिस्तुतो अग्निरिव परितश्चकास्ति काञ्चनगिरिः मेरो मूर्तने भगवत आत्मयोनिर्मथ्यत उपक्लुप्ताम् पुरीम् आयुधयोजनं साहस्रेम समचतुरस्राम साधकं विम वदन्ति तामण परितो लोकपालानाम् अष्टानाम यदा दिशम यदा रूपं दुर्यमानेन पुरो अष्टा उपक्लुप्ताः। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां पंचमस्कन्धे भुवनकोशवर्णनं नाम षोडशाध्यायः। श्रीहरे नमः श्रीहरे नमः श्रीहरे नमः। गोपिका जीवन गोविंद। अद सप्तदशोऽध्यायः। शिशुवाच तत्र भगवत साक्षात् यज्ञलिङ्गस्य विष्णुविक्रमद वामपादाङ्गुष्ठ नखनिर्भिन्न ऊत्वकाण्डगडाः विवरेण अन्तःप्रविष्टा या बाह्यजलधारा तच्चरणपङ्कज वनेजन अरुणकिञ्जल्क उपरञ्चित अखिलजगत् अकमलाबहो स्पर्शन अमला साक्षात् भगवत् पदित्या अणुपरक्षित अचो अभिधीयमाना अधिमहदा कालेन युगसहस्रोपलक्षणेन दिवो मुत्तिन् अवतार यत्तत् विष्णुपदमाहुः यत्र भाव वीरवृधः औत्ताणपाधिः परमबाहवद अस्मत्कुलदेवता चरणारविन्दोत्पमिति याम अनुसवणम् उत्कृष्यमाण भगवद्भक्तियोगेन दृढम कृत्यमाण अन्तर्हृदय औत्कण्ठ्य विवश अमीलितलोचनं युगलकुट्मलं विगलित अमलबाष्प कलया अभिव्यज्य मानरोम पुलको अधुनापि परमादरेण शिरसा पिबत्ति तदा शब्द ऋषयः तत्प्रभाव अभिज्ञा यां ननु तपस आत्यन्तिके सिद्धिर्येतावती भगवती सर्वात्मनि वासुदेवी अनुपरत भक्ति योग लाभे नैव उपेक्षिता यात्मकतयो मुक्तिमिवागतां ममक्षव इव सो बहुमानम् अत्यापि जडाजुडैरुद्वहन्ति तदो अनेक सहस्रकोटि विमानानीक संकुलदेवयाने नावतरन् संकुलदेवयाने न अवतरन्तीन्तु मण्डलम् आवार्य ब्रह्म सदने निपतति तत्र चतुर्था विद्यमाना चतुर्भिर्नाम चतुर्दशम अभिस्पन्दन्ति तदनधिपतिम् एवाभि निविशतिः सीता अलकनत्ता चक्षुर्वक्त्रेति सीता तु ब्रह्म सदनात् केसराचल आदिगिरि शिखरेभ्यो अधो अधः प्रश्रवन्ति गन्धमादनमूर्तसु पतित्वान्तरेण पत्रस्वर्षं प्राच्यां दिशि शारसमुद्रम् अभिप्रविशति एवं माल्यं पच्च शिखराणि निष्पतन्ति ततः अणुवरदवेगा केदमालम् अभिचक्षुप्रतीच्यां दिशि सरित्पतिं प्रविशति पत्राचोत्तरदो मेरुशिरसो निपतिता गिरिशिखरात् गिरिशिखरमधिहाय शृङ्गवतः शृङ्गादवस्यन्तमाना तत्तरांस्तु गुरुणविद उदिच्यां दिशि जलधिम् अभिप्रविशति तदेव अलगणन्त दक्षिणेन ब्रह्म सदनात् बहुनि गिरिगूढानि अतिक्रम्य हेमगूढा अधिरवस दररंहस रुडयन्ति भारतमभि वर्षं दक्षिणस्यां दिशि जलधिम् अभिप्रविशति यस्यां स्नानार्थं चागच्छत पुंस पदे पदे अश्वमेधराजसूयादीनां फलं न दुर्लभमिति अन्यच्च ददात्यस्य वर्षे वर्षे सन्ति बहुषु मेर्वादिगिरिदुहितर सदसः अत्रापि भारतम् एव वर्षं कर्मक्षेत्रम् अन्यानि 8 वर्षाणि स्वर्गिणां पुण्यशेषोपभोगस्थानानि बहुमानि स्वर्गपदानि व्यपदिशन्ति येषु पुरुषाणाम् आयुर्वर्षाणां देवकल्पानां नागायुधप्राणानां वज्रसंहरण बलवयो मोदं प्रमुदितं महासौरद मिथुन यवाय अववर्गवर्ष तृदैक गर्भकलत्राणां तत्र तु त्रेधायुगसमकालो वर्तते यत्र देवपतयः स्वैर्गणनायकैर्
विहितमहार्कणाः सर्वत्र कुसुमस्तबक फलकसलय श्रिया आणं यामानं विडबलता विडविपि उपसुम्बमान रुचिर वारण आश्रमा यदन वर्षगिरि द्रोणिष तथा च अमल जलाशयेषु विगच विगच विविधः नववनरुहा मुदित राजहंस जलकुक्कुट कारण्डव सारसचक्रवाहादिभिर्मधुकरनिखराकृतिभिर् उपगोचितेषु जलक्रीडादिभिर् विचित्रविनोदैः सुललितसुरसुन्दरीनां कामकरलविलास हासलीलावलोककृष्टमनोदृष्टय स्वैरं विहरन्ति नवस्वभिवर्षेषु भगवान् नारायणो महापुरुषाणां तदनुग्रहाय आत्मतत्त्वव्यूहेन आत्मनात्यापि सन्निधीयते इलावृतेत् भगवान् भव एक एव पुमान् ह्यन्यस्तत्रापरो निर्विशति भवान्यः शापनिमित्तज्ञो यत्प्रवेक्ष्यतः स्त्रीभावस्तत् पश्चात् वक्ष्यामि। भवानीनाथिः श्रीगणा अर्पुदसहस्रैः अवरुध्यमानो भगवतः चतुर्मूर्तिर्महापुरुषस्य दुरीयं तामसीं मूर्तिं प्रकृतिम् आत्मनः सङ्कर्षणसंख्याम् आत्मसमाधिरूपेण सन्निधाप्यैतत् अभिगृणन् भव उपदावधि। श्रीभगवानुवाच ओं नमो भगवते महापुरुषाय सर्वगुणसाङ्ख्यानाय अनन्ताय अव्यक्ताय नमः इति। भजे भजन्यारणपादपङ्कजं भगस्य कृष्णस्य परम्परायणं भक्तेष्वलं भावितभूतपावनं भवावहं त्वा भवभावमीश्वरं न यस्य मायागुणविचित्रवृत्तिभिः निरीक्षतो ह्यन्वपि दृष्टिरज्यते ईशे मया विषयता न अजितमञ्जुरं हसां हस्तं न मन्यते जिगीषुरात्मनः असत्रुषोऽयं प्रतिपादिमायः शिवेव मत्वास वदाम्रलोचनः न नागवत्वार्थन ईश्वरे ह्रिया यत्पादयो स्पर्शण दर्शितेन्द्रियः यमहुरस्य स्थितिजन्मसंयमं त्रिभिर्विहीनं यमनन्तं ऋषयः न वेद सिद्धार्थमिव क्वचित् स्थितं भूमण्डलं मूर्तसहस्रधामसु यस्यासत् गुणविग्रहो महान् विज्ञानदृष्ण्यो भगवान् च किल यत्सम्भवो अहम त्रिवृतस्वतेजसा वैकारिकं तामसमैन्द्रियं सृजे एते वयं यस्य वशे महात्मनः स्थिता सकुन्ता इव सूत्रयन्त्रितः महानहं वैकृततामसेन्द्रियः सृजाम सर्वे यत् अनुग्रहादिदं यन्निर्मितां कस्यपि कर्मपर्वणिं मायां जनो अयं गुणसर्गमोहितः न वेद विस्तारण योगमञ्चसा तस्मै नमस्ते प्रलयोदयात्मने। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां पंचमस्कन्धे सप्तदशोऽध्यायः। हरे नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द। अथ अष्टादशोऽध्यायः। श्रीसुकोवाच तदा च पत्रश्रवा नाम धर्मसुधस्तात्कुलपदयपुरुषः पत्राशवर्ष साक्षात् भगवद्वासुदेवस्य प्रियां तनुं धर्ममयं हयशेषाभिधानां परमेण समाधिना सन्निधाप्येदम् अभिगृह्णन्त उपधावन्ति। पत्रश्रवसुवचुः ओं नमो भगवते धर्माय आत्मविशोधनाय नमः इति। अहो विचित्रं भगवद्विचेष्टितं क्लन्तं जनो अयं हि मशन्न पश्यति ध्यायन् असत्यर्हि विकर्मसेवितं निर्हृत्य पुत्रं पितरं जिजीविषति वदन्ति विश्वं कवयस्मनस्परं पश्यन्ति चात्यात्मविदो विपश्चितः तदा विमुह्यन्ति तवाजमायः सुविस्मितं कृत्यमजमन्नतोस्मितं विश्वद्भवस्थानि निरोधकर्मदेः शवद्राकीकृतम् अत्यभावृतः व्यक्तं न चित्रं त्वयि कार्यकारणः सर्वात्मनि व्यतिरिक्ते च वस्तुतः वेदं निकान्ते तमसा तिरस्कृतानरसादलात्यो तदुरङ्गविग्रहः प्रत्यादिते वै कवि अभियाचते तस्मै नमस्ते अभितदेहिदायेधि हरिवर्षे चापि भगवन् नरहरिरूपेणास्ति तत्र उपग्रहण निमित्तमुत्तरात्राभिदास्ये तद्दयितमरूपं महापुरुषं गुणभाजनः महाभागवतः दैत्यदानवकुलतीर्थीकरण शीलाचरितप्रसादः अव्यवदान अनन्यभक्तियोगेन सह वत्सपुरुषैरूपास्ते इदं चोदाहरति। ओं नमो भगवते नरसिंहाय नमस्तेजस्तेजसे आविर्भव वज्रनग वज्रदंष्टकर्माशयान् रन्तय तमो ग्रसग्रस ओं स्वाहा अभयमात्मनि भूयिष्ठ ओं शौं स्वस्त्यस्तु विश्वस्य खलप्रसिद्धतां ध्यायन्तु बोधानि शिवं विदोदीय मनश्च पत्रं वजता तदोक्षजे आवेश्यदं न मदिरप्यः इदुहि माकारदारात्मज वित्तबन्धुषु सङ्गो यदि स्यात् भगवत्प्रियेषु नः
यप्राणवृत्त्या परितुष्ट आत्मवान् सिद्ध्यत्यधूरान्न तदेन्द्रिय प्रियः यत्सङ्गलप्तं निजवेद्य वैभवं तीर्थमुखसंस्पृशतां हि मानसं हरत्यज श्रुतिभिर्गतो अङ्गजं कोवेन सेवेद मुखन्तविक्रमं यस्यास्ति भक्तिर्भगवत्यकिञ्चन सर्वैर्गुणैस्तत्र समासते सुरः हरावभक्तस्य कुदा महद्गुण मनोहृदयेन सति तावतो बहिः हरिः साक्षात् भगवान् शरीरिणाम् आत्माजषाणाम् इव दोयमिप्सितम् आत्मजषणम् इव दोयमिप्सितं यत्त्वामहंस्तं यदि सज्जते गृहे तदा महत्त्वं वयसा दम्पतीनां तस्मात् रजो राग विषादं मञ्जुर्मानस्पृहा भयदैन्यादिमूलं यत्त्वा गृहं संसति चक्रवालं नृसिंहपादं भजता कुतोपयमिति केदमाळे अभि भगवान् कामदेवस्वरूपिणः लक्ष्म्यः प्रियचिकीर्षिकः प्रजापदे दुहितॄणां पुत्रान् तत्वर्षपदिनां पुरुष आयुषा अहोरात्र परिसंख्यानानाम यासं गर्भः महापुरुष महास्त्र देशसोद्वेजितं मानसं यत्वस्ताभ्यसवः संवत्सरान्ते विनिपतन्ति अधिवसुललितगतिविलास विलसित रुचिरहासल्लेस अवलोकलीलया किञ्चित् उत्तम्बित सुन्दरभ्रूमण्डलसुभग वदनारविन्दर्शिया रमं रमयन् इन्द्रियाणि रमयते तद्भगवतो मायामयं रूपं परमसमाधियोगेन रमादेवी संवत्सरस्य रात्रिषु प्रजापतिः दुहितृभिरुभेदहच्युच्च तत्पत्रिभिरुपास्ते इदं चोतहरति ओं हरां ह्रीं हुरुं ओं नमो भगवते ऋषिकेशाय सर्वगुणे विशेषविलक्षितात्मने आहूतीनां चित्तीनां चेतसां विशेषाणामध्याधिपतये षोडश कलाय छन्दोमयाय अन्नमयाय अमृतमयाय सर्वमयाय सहसे ओजसे बलाय कान्ताय कामाय नमस्ते उभयत्र भूयात् श्रियवृतस्तः ऋषिकेश्वरं स्वदः ख्यारात्यलोके पदिमाशासदे अन्यं तासं न देवैः परिमान्त्यपत्यं प्रियं धनायुंषि यदो अस्पतन्त्राः स वै पदे स्यात्तहुतोपयस्वयं समन्ततपातिपयातुरं जनं स एक एवेद रथमितो मयं नैवात्मलाभादपि मन्यते परं या तस्य देहे पादसरोरुहार्पणं निगामि यत्साखिल कामलम्पडा तदेव राशिप्सितं ईप्सितो अच्युतः यद्भक्तयाञ्छा भगवन् प्रतप्यते मत्प्राप्तयः अजेषसुरासुरातयस्तप्यन्ते वक्रमतव ऐन्द्रियेतियः तदे भवत्पादपरायणान्न मां विन्दन्त्यहं तत्तदया यदो अजितः सत्त्वमप्यच्युतः शिष्णे वन्तितं करां भुजं यत्वदतायि सात्वतां विभश्रिमां लक्ष्मभरेण्य मायया कैश्वरस्य हितमुर्मोहितं विभुरिति तं जिगच्छ भगवत प्रियतमं मात्स्यम् अवताररूपं तद्वर्षपुरुषस्त्रमणुः प्राक् प्रदर्शितं स इदानीम् अभिमहतः भक्तियोगेन आराधयतीतं चोदाहरति ओं नमो भगवते मुख्यतमाय नमः सत्त्वाय प्राणय औजसे सहसे बलाय महामत्स्याय नमेति अन्तर्बहिश्चाखिल लोकपालके अदृष्टरूपः विचरस्युरस्वनः स ईश्वरस्त्वमय इदमवशे अनय नाम्नः यदा तारुमयीं नरस्त्रियं यं लोकपालकः मत्सरध्वरा यत्त्वा यदन्त अभिप्रतक समेत्य च पादं न शेखर ते पद चतुष्पदः सरिसृपमस्तान् यदत्र दृश्यते भवान् युगान्तार्णव ऊर्मिमालिनी श्रोणिम् इमाम् ओषधि वीरुदां निधिं मया सहोरक्रमदे अज अवोजसा तस्मै जगत्प्राणगणात्मने नमैति हिरण्मय अभि भगवन् निवसति कूर्मधनं विप्राणस्तस्यः तत्प्रियतमं धनुर्मध्यमा सह वर्षपुरुषै पितृगणाधिपतिरुपतापति मन्त्रमिमं चाणुजपति ओं नमो भगवते अहुभारय सर्वसत्त्वगुणविशेषणाय अणुपलक्षितस्थानाय नमो वर्ष्मणे नमो भुम्ने नमो नमः अवस्थानाय नमस्ते यत्रूपमेदन निजमाय अर्पितम् अर्थस्वरूपं बहुरूपरूपितं संख्यान यस्यास्त्य यदोपलम्बनात् तस्मै नमस्ते अभ्यपदेशरूपिणे जरायुतं श्वेतजम् अण्डजोत्पितं चराचरं देवर्षि पितृबोधमैत्रियं चौकं श्रुतिः शैलसरित् समुद्र तीव्रग्रहक्षेत्यभिधेय एकः यस्मिन् असङ्ख्येयं विशेषनाम रूपाकृतः कविभिः कल्पितेयम् संख्यायया सप्तदृशा पणीयते तस्मै नमः सांख्यनिदर्शनाय ते इति उत्तरशच्च पुरुषो
भगवान् यज्ञपुरुषः कृतवराहरूप आस्ते तन्तु देवी वैशभुः सह गुरुविन् आस्कलितभक्तियोगेनो उपधावति इमं च परमम् उपनिषदम् आवर्तयति। ओं नमो भगवते मन्दतत्त्वलिङ्गाय यक्षक्रदवे महात्परा अवयवाय महापुरुषाय नमः कर्मशुक्लाय त्रिभुवाय नमस्ते। यस्य स्वरूपं कवयो विवक्षितो गुणेशधारिष्विपजातवेदसं मत्नन्ति मत्ता मनसा चित्रक्षभः गूढम क्रियात्तैर्नम ईरितात्मने प्रव्यक्रिया ह्यत्वयने एष कर्तृभिर्मायागुणैर्वस्तुनिरीक्षितात्मने अन्विषय अंगादिशयात्मबुद्धिभिर् निरस्तमाया कृतये नमो नमः। करोति हे विस्पस्थिति संयमोदयम यत्स्यप्सितं नेप्सितं ईक्षितुर्गुणैः माया यदा यो प्रमदे तदा श्रियं ग्रामणो नमस्ते गुणकर्मसाक्षिणे प्रमत्यदैत्यं प्रतिवारणं वृधे यो मम असया जगदादिसुकरः तत्त्वाकृतं शहे यदगात् वदन्पदः क्रीडा निवेभः प्रणतास्मि तं विभुं विधि। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां पञ्चमस्कन्धे भुवनकोशवर्णनं नाम 18 श्रीहरिनाम शरणः गोपिका जीवनस्मरण गोविन्द गोविन्द। आदिकोणविंशोऽध्यायः। श्रीसुवाच किं वर्षे भगवन्तम् आदिपुरुषं लक्ष्मणाग्रजं सीताभिरामं रामं तच्चरणसन्निकर्षाभिरतः परमबाहवदो हनुमान् सह विश्वम्भर्षे अविरतभक्तिरुपास्ते आश्रयेण सह गन्धर्वैरनुगीयमाणः परमकल्याणिं भगवत्कथां समुपशृणोति स्वयं चेदं गायति। ओं नमो भगवते उत्तमश्लोकाय नमः आद्यलक्षणशीलव्रताय नमः उपशिक्षितात्मन उपासितलोकाय नमः साधुवादनिकषणाय नमो ब्रह्मण्यदेवाय महापुरुषाय महाराजाय नमः। इति यत्तद्विसुत्त अनुभवमात्रमेकमस्वतेजसा त्वस्तुगुणव्यवस्थं प्रत्यक्प्रशन्तं सुधियोपलम्बनं क्षणामुरुपुनिरहं प्रपद्ये मत्यावतारस्तेह मत्यशिक्षणं रक्षोपदायैव न केवलं विभो कुदान्यथा स्यात्रवतस्व आत्मनः सीताकृतानि व्यसनान्यीश्वरस्य न वै स आत्मपदं सुहृत्तमः सक्तस्त्रिलोक्याम भगवान् वासुदेवः न स्त्रीकृतं कष्मलमष्टवीत न लक्ष्मणं चापि विघातुमर्हति न जन्मनो न महदो न सौभगं न वाङ् न बुद्धिर्न आकृतिस्य दोषहेतुः दैर्विशिष्टाणपि न वनोगसश्चकार संख्ये बद लक्ष्मणाग्रजः सुरो असुर वाप्यद वानरो नरः सर्वात्मनः सुकृतज्ञमुत्तमं भजेद रामं मनुजाकृतिं हरिं य उत्तरायणे यत् कौसलान् दिवमिति। य उत्तरायणयत् कौसलान् दिवमिति। भारते अभिवर्षे भगवान् नरनारायणाख्य आकल्पान्तम् उपचेत धर्म ज्ञान वैराग्य ऐश्वर्य उपशमो परमात्मा उपलम्बनम् अनुग्रहाय आत्मपदाम अनुकम्पया लभो अव्यक्तगतिश्चरति। तब भगवान् नारदो वर्णाश्रमपदिभिर् भारतिभिः प्रजाभिर्भगवत्प्रोक्ताभ्यां साङ्ख्ययोगाभ्यां भगवत् अनुभावोपवर्णनं सावर्णिर् उपदेक्ष्यमाणः परमभक्तिभावेन उपसरति इदं चापि गृह्णाति। ओं नमो भगवते उपशमशीलाय उपरदानात्म्याय नमो अकिञ्चन वित्ताय ऋषिऋषभाय नरनारायणाय परमहंस परमगुरवे आत्मारामाधिपतये नमो नमः। इति गायति चेतं कर्तास्त्य सर्गादिषु यो न भक्त्यते न हन्यते देह कदो अभिदैहिकैः दृष्टर्न दृक्यस्यः गुणैर्विदुच्यते तस्मै नमः असक्तविविक्तसाक्षिणे। इदं हि योगेश्वर योगनैपुणं हिरण्यगर्भः भगवन् जगात यत् यदन्तकाले त्वयि निर्गुणे मनोः भक्त्यः तदिदोज्जित दुष्कले वरः यदि कामुष्मिकं कामलम्बडः स्वदेशदारेषु धनेषु चिन्तयन् सङ्गीतविद्वान् कुकले वरात्ययात् यस्तस्य यत्नश्रम एव केवलं तन्न प्रभुत्वं कुकले वरार्पितां तन्मायया अहं ममदाम् अलोक्षज विन्त्याम येनास्तु भजम सुदुर्भितां विदेहि योगं त्वयि न स्वभावमिति। भारते अभ्यस्मिन् वर्षे सरिचैलः सन्ति बहवो मलयो मङ्गलप्रस्थो मैनवस्त्रिकूट ऋषभः कोडक कोल्लक सह्यो देवगिरि ऋष्यमूग श्रीशैलः वेङ्कटो महेन्द्रो वारिदारो विन्ध्य शक्तिमान् वृक्षगिरिः पारियात्रः द्रोण चित्रकूटो
गोवर्तन रैवदक ककुव नीलो गोगामुग इंद्रगील कामगिरिरिति चान्यच्च सदसहस्रशः शैलास्तेषां निदम्ब प्रभवा नदानत्यस्य सन्त्यसङ्ख्याताः एतासाम् अवो भारत्य प्रजा नामभिर्येव पुनन्ति नाम आत्मा चोपस्पृशन्ति चंद्रवसा ताम्रवर्णी अवडोदा कृतमाला वैहायसी कावेरी वेणी पयस्विनी शर्करावर्ता ತುಂಗಭದ್ರಾ ಕೃಷ್ಣ ವ್ಯಂಗ್ಯ ಭೀಮನದಿ ಗೋದಾವರಿ ನಿರ್ವಿಂತ್ಯ ಪಯೋಷ್ಣಿ ದಾಬಿ ರೇವ ಸರಸ ನರ್ಮದಾ ಚರ್ಮನ್ವದಿ ಸಿಂಧುರಂತೆ ಶೋಣಶ್ಚ ನದು ಮಹಾನದಿ ವೇದಸ್ಪತಿ ಋಷಿಕುಲ್ಯ ತ್ರಿಸಾಮ ಕೌಶಿಕಿ ಮಂದಾಗಿನಿ ಯಮುನಾ ಸರಸ್ವತಿ ತ್ರಿಷತ್ವತಿ ಗೋಮತಿ ಸರಯು ರೋಧಸ್ವತಿ ಸಪ್ತಪತಿ ಸುಷೋತ್ಮ ಸದತೃ ಚಂದ್ರಭಾಗ ಮರುತ್ವೃತ ವಿತಸ್ತ ಅಸಿಗ್ನಿ ವಿಶ್ವೇದಿ ಮಹಾನದ್ಯಃ ಚಂದ್ರವಸ ತಾಮ್ರವರ್ಣಿ ಅವಡೋದ ಕೃತಮಾಲ ವೈಹಾಯಸಿ ಕಾವೇರಿ ವೇಣಿ ಪಯಸ್ವಿನಿ ಶರ್ಕರಾವತ್ತ ತುಂಗಭದ್ರ कृष्णा वेण्या भीमरदी गोदावरी निर्विंत्य पयोष्णी ताबी रेवा सरसा नर्मदा चर्मन्वदी सिंधुरंत शोणश्च नदु महानदी वेदस्पति ऋषिकुल्य त्रिसामा कौशिकी मंदाकिनी यमुना सरस्वती त्रिषत्वती गोमती सरयू रोधस्वती सप्तपदी सुषमा शततृश्चंद्रभागा मरुत्वता वितस्ता असिग्नि विश्वेदि महानद्यः अस्मिन् एव वर्षे पुरुषे लब्धजन्मभिः शुक्ललोहित कृष्णवर्णेन स्वारब्धेन कर्मणः दिव्यमानुष नारगगतयो बह्व्य आत्मः आनुपूर्व्येण सर्वा ह्येव सर्वेषां विधीयन्ते यदा वर्णविधानम् अपवर्गश्चापि भवति यो असो भगवति सर्वभूत आत्मन्यात्मन्ये अनिरुक्त अनिलयने परमात्मनि वासुदेवे अनन्य निमित्त भक्ति योग लक्षण नानागति निमित्त अविद्या रंधनत्वारेण यथा हि महापुरुष पुरुष प्रसंगः एतद्भिः देवा गायन्ति अहो अमिषम किम् आहारशोभनं प्रसन्न येषां सिद्धुत स्वयं हरिः ये जन्म लब्धं दृशु भारताजिरे मुकुन्दसेव औवैकं स्पृहाहीनः किं दुष्करेण कृतिभिस्तवो हृदय दानादिभिर्वा त्युजयेन पल्कुना नयत्र नारायण पाद पंकज स्मृति प्रमुष्ट अतिशयंत्रियोत्सवात् कल्पायुषं स्थान जयात् पुनर्भवात् क्षणायुषं भारत भूजयो वरम क्षणायुषां भारत भूजयो वरम क्षणेन मर्त्येन कृतं मनस्विनः संन्यस्य संयान्त्यभयं पदं हरिः न यत्र वैकुण्ठ कथा सुधाभः न साधव भागवतस्तदाश्रयः न यत्र यज्ञेश महामहोत्सवः सुरेशलोह अभिनवैः सेव्यतां प्राप्तान्तर्जातिं त्वहये च गन्तवो ज्ञानक्रियाद्रव्यकलापसम्प्रदां न वै यतेरन्नमो पुनर्भवायते भूयो वनोग इव यान्तिर्मन्थनम् ऐषत्तया बर्हिषि भागवशो हविर्निरुद्धमिष्टिम विधिमन्त्रवस्तुतः एकप्रदं नामभिराहुतो मुदा कृष्णादिपूर्णं स्वयमाशिषं प्रभुः सत्यं दृशत्यत्युदम् अत्युदोनृणां नैव ततो यत् पुनरत्युदा यतः स्वयं विदत्ते निज भजताम् अनिच्छताम् इच्छाभिधानं निजपादपल्लवम् यत्यत्र न स्वर्गसुखावशेषितं सृष्टस्य सूक्तस्य कृतस्य शोभनं जनाजनाभिः श्रुतिमज्जन्म न स्याद् वर्षे हरिर्यद् भजतां शं धनोति शिष्कोच जम्बुत्यतस्य च राजन् भवत्येवानष्टौ हैग उपदिशन्ति साहरात्मजश्च अन्वेषण इमां महिं परितोः निगतद्भिर् उपकल्पितान् तत्यथा स्वर्णप्रस्थस्य चन्द्रशुक्ल आवर्तन रमणः मन्दरहरिण पाञ्चजन्य सिंहलः रङ्गेदि एवं तप भारतोत्तम जम्बुद्वीप वर्ष विभागो यथोपदेशम् उपवर्णित इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां पंचमस्कन्धे जम्बुद्वीप वर्णनं नामैकोनविंशोऽध्यायः श्रीहरिणमः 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 गोपिकाजीवनस्मरणं गोविन्द गोविन्द अधविंशोऽध्यायः श्रीवाच अध परम प्रक्षादिनो प्रमाणलक्षण संस्थानदो वर्ष विभाग उपवर्ण्यते जम्बुद्वीप अयं यावत् प्रमाण विस्तारस्तावदा शारोदधिना परिवेष्टदो यथा मेरुजम्बाक्येन लवणोदधिरवि ततोः त्रिगुणविशालेन लक्षाख्येन परिक्षुप्त यदा परिगा वाक्योपवनेन लक्षो जम्बु प्रमाणो त्रिवाक्यागरो हिरण्मयबुद्धिदो यत्राग्निरुपास्ते शब्दजिह्वस्य तस्य आदिपति प्रियव्रतात्मज यत्नजिह्वः स्वयं
स्वं द्वीपं सप्तवर्षाणि विभज्य सप्तवर्षनामप्य आत्मजप्य आहलय्य स्वयम् आत्मयोगेन उपरराम शिवं यवसं सुभद्रम शान्तं क्षेम अमृतम् अभयम् इति वर्षाणि देशु गिरियो नात्यस्य शब्दैव अभिज्ञातः मणिगूढः वज्रगूढ इन्द्रसेनो ज्योतिष्मान् सुवर्णः हिरण्यष्टिवो मेघमाल इति सेतुशैलाः अरुणा नृम्ना आङ्गिरसि सावित्री सुप्रभात ऋतं परा सत्यं परा इति महानद्य व्यासम जडोपस्पर्शन विद्युत रजस्तमसो हंसपदङ्गोत्वायन सत्याङ्ग संज्ञश्चत्वारो वर्ण सहस्रायुषो विबुधोपम् असन्दर्शनं प्रजानन स्वर्गद्वारं त्रय्यः विद्यया भगवन्तं त्रयीमयं शोचम् आत्मानं व्यजन्ते रत्नस्य विष्णुरूपं यत् सत्यस्यस्य ब्रह्मणः अमृतस्य च मृत्युश्च सूर्यमात्मानमीमहीति रक्षादिषु पंचसु पुरुषाणाम् आयुरिन्द्रियम् ओजन सहोबलम बुद्धिर्विक्रम इति च सर्वेषाम् औत्पत्तिः सिद्धिर् अविशेषेण वर्तते लक्ष स समानेन इक्षुरसोदेन आवृतो यथा तथा तेव अभि शाल्मलः त्रिगुणविशालः समानेन सुरेदेनावृतः परिवृते यत्र हवैः शाल्मलिः रक्षायाम यस्यां भावखिलः निलयम् आहुर भगवदश्चन्दस्तुतः पदत्रिराजस्य सा त्रिबहोदये उपलक्ष्यते तत्त्वैवाधिपतिः प्रियव्रतात्मजो यक्षवाहस्वसुतेभ्यः शब्दप्यस्तन्नामानि शब्दवर्षाणि व्यभजत् सुरोचनं सौमनस्यं रमणगम देववर्षम पारिभद्रम पारिभद्रम आप्यायनम् अभिज्ञातमिति तेषु वर्षात्रयः नत्यश्च शब्दैव अभिज्ञातः स्वरस सतशृङ्गः वामदेव कुन्द मुहन्त पुष्पवर्षः सतश्रुतिरिति अनुमति शनिवाहे सरस्वती गुः रजनी दन्ता राखीति तत्वर्षपुरुषा सुतधरे वीर्यधर वसुन्धरे शन्दरे संज्ञा भगवन्तं वेदमयं सोमम् आत्मानं वेदेन यजन्ते स्वगोभिः पितृदेवेभ्यः विभजन कृष्णशुक्लयोः प्रजानां सर्वासां राजान्त सोमन आस्तिति एवं सुरादात् बहिस्तत् त्रिगणः समानेनावृतः हृदयेन यदा पूर्व कृशत्वेवो यस्मिन् कृशस्तम्भो देशकृतस्तत्ते त्रिवाक्याखरो ज्वलनम् इवापरः शस्परोचषा दिशः बुधाचयति तत्त्वैपवधिः प्रयवृतः राजन् हिरण्यरेदो नाम स्वमस्त्वं सप्तप्य स्वपुत्रेभ्य यदा बाहुं विपच्य स्वयं तव आतिष्ठत वसुदानं दृढं रुचि न आविगुप्तस्तुत्य प्रतिविविक्त वामदेव नामप्यः तेषां वर्षेषु सीमागिरियो नद्यश्च अभिज्ञाता सप्तैव चक्रचतुर्शृङ्गः कपिलचित्रकूटा देवानीक उत्परोमा त्रिवेण इति रसकुल्या मधुकुल्या मित्रविन्ता श्रुतविन्ता देवगर्भा कृतच्युता मन्त्रमालेति यासां पयोभिः कुशत्वी बहुगसः कुशल कोविदाभियुक्तं कुलकसंज्ञा भगवन्तं जातवेदसरूपिणं कर्मकौशलेन यजन्ते परस्य ब्रह्मणः साक्षात् जातवेदो असि हव्यवाट् देवानां पुरुषाङ्गानां यज्ञेन पुरुषं यजेति तदा कृतादात् बहिः क्रोञ्चत्रिभो द्विगुणः स्वमानेन क्षीरोदेन परितमुपक्लुप्तो ऋतो यदा कुशत्रिभः कृतोदेन यस्मिन् क्रौञ्चो नाम पर्वतराजो तीव नाम निर्वर्तक आस्ते यो असौ गुहं प्रहृणोन्मदित निदम्ब कुञ्च अभि क्षीरोदेन आसिज्यमानो भगवता वर्णेन अभिगुप्तो विभयो बभूव अस्मिन् अभिः त्रयवृद्धो कृतपृष्ठनामाधिपतिः स्वे द्विभिः वर्षाणि शब्दविपच्यतेषु पुत्रनामसु शब्दरिक्ताधान् हर्षवान् निवेश्य स्वयं भगवान् भगवतः परमकल्याणयशस आत्मभूतस्य हरिस्य चरणारविन्दम् उपजगाम आमो मधुरुखा मेघपृष्ठसुधाम प्राजिष्टौ लोहितार्ण वनस्पतिरिति कृतपृष्ठसुधास्तेषां वर्षगिर्या सप्तैव नत्यश्चाभिख्याता शुक्लो वर्तमानो भोजन उपबर्हिनो नन्तो नन्तन सर्वतोपत्र इति अवया अमृतौघा आजिका तीर्थवती वृत्तिरूपवती पवित्रवती शुक्लेति यासम् अम्ब पवित्रम् अमलम् उपयुञ्चानः पुरुषः द्रविणे देवकसंज्ञा वर्षपुरुष आवमुयम देवमवाम पूर्णेन अञ्चलिना यजन्ते आवपुरुष विद्या
ऊर्जास्त पुनन्तिर्भुर्भुव सुवः दा नः पुनिदाम एवक्निः स्पृशताम् आत्मना भुव इति एवं परस्तात् क्षीरोद आत्मपरिद उपवेशितः साहत्येभः त्वात्रिंशत् लक्षयोजनयाम समानेन च तदिमण्डोदरेण परितो यस्मिन् शाखो नाम महीरुह स्वक्षेत्रव्यवदेशको यस्यः महासुरभि कन्दस्तमत्वेवम् अनुवासयति तस्यापि प्रयव्रतः एवादिपतिर्नाम्नः मेधातिथिः स्व अभिव्यपज्य सप्तः वर्षाणि पुत्रनामानि देशे स्वात्मजान् पुरो जवं मनोजव पवमानध्वम्राणीह चित्तदेहं बहुरूप विश्वतार संज्ञान् निधाप्य अधिपतिन् स्वजं भगवत्यनन्त आवेशितम् अधिस्तपोवनं प्रविवेश एतेषां वर्षमर्यादा गिर्यो अत्यस्य सप्तैव ईशानम् उरुशृङ्गो बलवत्र शतकेशर सहस्रश्रोधो देवपालो महानस इति अनघ आयुर्ध अभयस्पृष्टिर् अपराजिता पञ्चपतिः सहस्रश्रुति रजत्रतिरिति तत्वर्षपुरुषावृत व्रत सत्यव्रत दानव्रत अणुव्रत नामानो भगवन्तं पायवात्मकं प्राणायाम विदुद रजस्तमसः परमसमाधिना यजन्ते अन्धप्रविश्य बोधने यो पिबत्यात्मकेतुभिः अन्तर्यामीश्वर साक्षात् पादुनो यत्वशे स्फुटम् एवमेव तदिमण्डोदात्त परतः पुष्करद्वीपस्ततो त्रिगुणायाम समन्तत उपकल्पित समानेन स्वादुदकेन समुद्रेण बहिरावृतो यस्मिन् बृहत् पुष्करं ज्वरण शिखर अमलग ज्वरण शिगामल कनक पत्रायुधायुधम भगवत कमलासनस्या आद्यासनं परिकल्पितं तत्पिबमत्यः मानसोत्तरम् आणामैक एवर्वाचीनं पराचीन वर्षयोर्मर्यादा चलो छायायामो यत्तत् चतुर्षु दिक्षु चत्वारि पुराणि लोकपालानाम् इन्द्रादिनम यद्विपरिष्टात् सूर्यरथस्य वेदपरिभ्रमदः संवत्सरात्मकं चक्रं देवानाम् अहोरात्राख्यं परिभ्रमति तत्त्वस्याप्याधिपतिः प्रियव्रतविधिहोत्रः नाम तस्यात्मजो रवणकदादिनामानः हर्षपतिः नियुज्यं स स्वयं पूर्वजवत् भगवत्कर्मशीलः एवास्ते तत्वर्षपुरुषा भगवन्तं ब्रह्मरूपिणं सकर्मगेन कर्मणः आराधयन्तीदं चोदाहरन्ति एतत् कर्ममयं लिङ्गं ब्रह्मलिङ्गं जनो अर्चयत् एकान्तमत्वयं शान्तं तस्मै भगवते नमः इति ऋषिवाच ततः परस्तात् लोकालोकानामाचलो लोकालोकयोरन्तरालिः परितः उपक्षिप्तः यावन्मानसोत्तरं येर्वोरन्तरं तावद्धि भूमिः काञ्चन्यन्याम् आदर्शदलोपमा यस्यां प्रहितः पदार्थनः कथञ्चित् पुनः प्रत्युपलभ्यते तस्मात् सर्वसत्त्वपरिहृता आसीत् लोक आलोक इति समाख्या यत् अनेन अचलेन लोक आलोक अस्याः अन्तर्वर्तिना अवस्थाप्यते स लोकत्रयान्ते परित ईश्वरेण विहितो यस्मात् सूर्यादीनां ध्रुवा अभवर्गाणां ज्योतिर्गणानां गवस्तयोर्वाचीनां स्त्रीं लोकाणाभितन्बाणा न कदाचित् पराचीनः भवितुम् उत्सहन्ते तावन् उन्नः नायामः एतावन् लोकविन्यासो मानलक्षणसंस्थाभिः कविभिः सदुः 50 कोटिगणितस्य भूगोलस्य दुर्यबाहो अयं लोकाचलः तत् वरिष्ठात् स्वात्मयोनिना अखिलजगत् गुरुना अधिनिवेशिता ये रथपतये वृषभः पुष्करचूडो वामनः अपराजित इति सकललोकस्थिति हेतवः तेषां स्वविभूतिनः लोकपालनं च
विविध विद्यव ब्रह्मणः भगवान् परम महापुरुष महाविभूतिपति अंतर्याम्यात्मनः विशुद्ध सत्वम धर्म ज्ञान वैराग्य ऐश्वर्यात् अष्टमहासिद्धि उपलक्षणम विश्वक्र सेनादिभिः स्वपार्षद प्रवृहि हरिवारिदो यजवरायुधोपशोभिते यजभुजदण्डैः सन्धार्यमाण तस्मिन् गिरिवर्हे समन्तात् सकललोक स्वस्ति आस्ते आकल्पम् एवं वेश्यं गद एष भगवान् आत्मयोग मायया विरचित विविधलोकं यत्र गोविदा यद्यत्तः यो अन्तर्विस्तारं येदनः शलोक परिमाणं च व्याख्यातम् यत् बहिर्लोक अलोकाचलत् अतः परस्तात् योगेश्वरगतं विशत्ताम् उदाहरन्ति अण्डमध्यगतः सूर्योच्चाव भूम्योर् यदन्तरं सूर्य अण्डगोलयोर्मध्ये गोच्ये स्युः पंचविंशतिः तदे अंड एव एष एतस्मिन् यत् तदो मार्तण्ड इति व्यपदेशः हिरण्यकल्पैः यत् हिरण्य अंडं समुद्भवः सूर्येण हि विभज्यन्ते दशकर्मत्योर्महीविदा स्वर्गावर्गौ नरकः रसौ च सर्वशः देवदिव्यं मनुष्याणां सरिसृप सवीरुदां सर्वजीवनिकायानां सूर्य आत्मा त्रिगेश्वरः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां पंचमस्कन्धे भुवनकोशवर्णने समुद्रवर्ष सन्निवेश परिमाणलक्षण विंशाध्यायः श्रीहरिनमः श्रीहरिनमः श्रीहरे नमः गोपिकाजीवनस्मरणं गोविन्द गोविन्द अधिकविंशाध्यायः श्रीवाच एतावनेव भूपोलकस्य सन्निवेशः प्रमाणलक्षणतो व्याख्यातः एदिन हि दिवो मण्डलमाणं तद्वित् उपदिशन्ति यदा त्रितलयोर् निष्पावादिनां दे अंतरेण अंतरिक्षं तत् उभयं सन्तितं यन्मत्यगतः भगवंस् दवदां पदिस्तवेन आदवेन त्रिलोकं पदपत्य बभास यद्या आत्मभासा एष उदकयेन दक्षिणायन वैशुवद संज्ञा अविर्पान्त्यशैत्रीय समानाविर्गतिभिर आरोहण अवरोहण समानस्थानेषु यदा सवनम् अविपत्यमाण महरादिषु राशिषु अहोरात्राणि दीर्घह्रस्वसमानानि विदत्ते यदा मेषदुलयोर्वर्तते तदा अहोरात्राणि समानानि भवन्ति यदा वृषभादिषु पंचसु च राशिषु चरति तदा हान्येव वर्तन्ते ह्रसति च मासि एकैकया कलिका रात्रिषु यदा वृश्चिकादिषु पंचसु वर्तते तदा अहोरात्राणि विपर्ययानि भवन्ति यावत् दक्षिणायन महानि वर्तन्ते यावत् उदकयनम रात्रयः एवं नवकोट्यः पंचाशल्लक्षाणि योजनानां मानसत्वगिरि परिवर्तन उपदिशन्ति तस्मिन् ऐन्द्रियपुरीं पूर्वस्मात् मेरुर्देवदानीं नाम दक्षिणतो यां संयमनीं नाम पश्चात् वारुणीं निम्लोचनीं नाम उत्तरतः सौम्यं विवाहवरीं नाम तासोदयं मध्याह्नास्तमयं निषीदानीदि बोधनं प्रवृत्तिनिवृत्तिं निमित्तानि समयविशेषेण मेधचतुर्दशं तत्रत्यानां निवसम् अत्यङ्गत एव सदा आदित्यस्तपति सव्येन अचलं दक्षिणेन वरोधि यत्रोदेदि तस्यः समानसूत्रनिपाते निम्लोचति यत्र क्वचन स्यन्तेन अभितपति वास्त्यहैषः समानसूत्रनिपातिः प्रस्वापयति तत्र कथं न पश्यन्ति एतं समनुपश्येरन् यदा चैन्द्रिया प्रत्यः प्रचरते पंचदश कडिकाभिर्याम्यां सपादकोटिद्वयं योजनानः सार्धद्वादशलक्षाणि साधिकानि चोपयादि च उपयादि एवं ततः वारुणिं सौम्यम् ऐन्द्रियं च पुनस्तदान्यच्च ग्रह सोमादयो नक्षत्रे सह ज्योतिश्चक्रे समप्युत्यन्ति सहवा निम्लोचन्ते एवं मुहूर्तेन चतुस्त्रिंशल्लक्षयोजना अष्टशताधिकानि सौरो रजस्त्रयीमयो असुव चतस्रुषु परिवर्तते पुरुषु यस्यैकं चक्रं द्वादशारं सन्नेमिः त्रिनाभि
संवत्सरात्मकं समामनन्ति तस्याक्षो मेरोरमुत्तनि तदोः मानसोत्तरे हृदे दरबाको यत्र प्रेतम रविरथचक्रम तैलयन्त्रचक्रवत् प्रमन् मानसोत्तरगिरोः परिप्रमदि तस्मिन् अक्षकृतमूलो तिदियः अक्षस दुर्यमानेन सस्मितस्तैलयन्त्र अक्षवत् ध्रुवे हृदपरिभागः रथनिडस्तुः शतलक्षयोजना यद तत्प्रियं भाग विशालस्तावान् अतिरथयुगो शत्रः हयश्चन्तो नामान् सप्त अरुणयोजिता वहन्ति देवमादित्यं पुरस्तत् सविदुररुणः पश्चाश्च नियुक्तः सौत्यकर्मणिः विलास्ते तदा बालहिल्या ऋषयः अङ्गुष्ठपर्वमात्रः षष्टिसहस्राणि वरदस्वर्जमसूक्तवाहाय नियुक्त संस्तवन्ति तदान्यच्चः ऋषयः गन्धर्वाप्सरसो नाः ग्रामण्यो याददानदेवः इत्यैकैकशो गणाः सप्तशतदशमासि भगवन्तं सूर्यम् आत्मानं नानानामानं नानानामानः पृथक् कर्मभिन्नं तन्तुष उपासते लक्षत्रं सप्त नवकोटियोजना परिमण्डलं भूवलयस्य क्षणेन सगव्युत्तरं 3,000 योजनानि स पुङ्क्ते। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां पञ्चमस्कन्धे ज्योतिश्चक्रसूर्यरथमण्डलवर्णनं नामैकविंशोऽध्यायः। अदत्वाविंशोऽध्यायः रजवाच यदेतत् भगवद् आदित्यस्य मेरुं ध्रुवं च प्रदक्षिणेन परिक्रामदो राशिनम् अभिमुखं प्रचलितं च प्रदक्षिणं भगवतो उपवर्णितम् अमर्ष्यः वयं कथम् कथमनुमीमहीति सहोवाच यदा कुलाचलन् कथम् अणुम् इमि महीति सहोवाच यदा कुलालचक्रेण प्रमदाम तथा श्रयाणां पिपीलिकादीनां तदिरन्यैः प्रदेशान्तरेषु अप्युपलप्यमानत्वादेव नक्षत्रराशिभिरुपलक्षितेन कालचक्रेण ध्रुवं मेरुं च प्रदक्षिणेन परितापता सह परितापमानानां तदाश्रयाणां सूर्यादीनां ग्रहाणां कदिरन्यैव नक्षत्रान्तरे राश्यन्तरे चोपलप्यं मानत्वात् स एषः भगवान् आदिपुरुष एव साक्षात् नारायणो लोकानां स्वस्ति आत्मानं त्रयमयं कर्म विशुद्धिनिमित्तं कविभिरपि च वेदिनः विजिज्ञास्यमानो द्वादशदा विपच्यदर्शत्सु वसन्तादिषु ऋतुषु यदोपजोषं ऋतुगुणान् विदधाति तमेदमिह पुरुषास्त्रयः विद्ययः वर्णाश्रमाचार अणुपदा उच्चावचैः कर्मभिरार्णादिन् योगविधानश्च क्षत्रयः यजन्तो अञ्जसा श्रेयः समुदिगच्छन्ति अतस एव आत्मलोकानां चावा पृथिव्यन्तरेण नवो वलयस्य कालचक्रगतो द्वादश मासानुपुङ्क्तेः राशिसङ्ख्यान् सवत्सरा अवयवान् मासः पक्षत्रयं दिवा लक्ष्यं चेतिः सवादर्शयत्वयम् उपदिशन्ति यावतः षष्ठवंशं भुञ्चेत् स वै रुद्रयुज्यपदिश्यते संवत्सरा अवयवः आदच्यः यावदात्यः नवो विद्यम प्रचलितिः तं कालम् अयनम् आचक्षते अदच यावन् अवमण्डलं सह त्याव पृथिव्योर्मण्डलाब्जां कात्स्येन सह मुञ्चेत तं कालं संवत्सरं परिवत्सरम् इडावत्सरम् अणुवत्सरं वत्सरमिति बाणोर्मान्त्यसैन्त्र्य समगतिभिः समामनन्ति एवं चन्द्रमा अर्कगवस्तिभ्यः उपरिष्टाल् लक्षयोजनद उपलभ्यमानः अर्कस्कः संवत्सरमुक्तिं पक्षाब्जं मासमुक्तिं शपादर्क्षाभ्यां हिरणैव लक्षभुक्तिम् अक्रचारिः तदतरं गमनः भुङ्क्ते अथ चाबुज्यमाना अविश्च
कलाभिरमराणां श्रेयः मानाभिश्चः कलाभिः पितॄणाम् अहोरात्राणिः पूर्वम् अक्षापरपक्षाभ्यां विदन् बाणः सर्वजीवनिवः प्राणो जीवचैहिम् एकं नक्षत्रं त्रिशत मुहूर्तैर्भुङ्क्ते एष षोडशकलः पुरुषः भगवान् मनोमय अन्नमयो अमृतमयो देवपितृमनुष्यभूतपशुपक्षी सरीसृप विरुदां प्राणाप्यायनशीलत्वात् सर्वमय इति वर्णयन्ति। तदुपरिष्टात् त्रिलक्षयोजनतो नक्षत्राणि मेरं दक्षिणेनैव कालायन ईश्वरयोजितानि सहावे यदा 28। तदुपरिष्टात् उषणां त्रिलक्षयोजनत उपलभ्यते परतः सहैव च मार्गस्य शैत्र्यमान्त्य साम्य अविगतिभिरर्कवच्चरति लोकानां नित्यता अनुकूल एव प्रायेण वर्षयंश्चारणेन न अनुमीयते स गृहोपशमनः वचनसा बुधः व्याख्यातस्तद उपरिष्टात् त्रिलक्षयोजनतो बुधः सोमसुद उपलभ्यमान प्रायः शुभकृत्यदार्कात् व्यतिरिच्यते तदादिवादाप्रायणः दृष्ट्यादि वयम् आशंसते अद उत्तम अंगारको अभियोजनलक्षद्वदयम् उपलभ्यमानस्त्रिभिः पक्षरेखैकशः राशिन्त्वादश अणुपुङ्क्ते यदि वक्रेण अभिवर्तते प्रायेण अशुभग्रहो अकशंसः तदुपरिष्टात् त्रिलक्षयोजना अन्तर्गतः भगवान् बृहस्पतिरेखैकस्मिन् राशौ परिवत्सरं चरति यदि न वक्रः स्यात् प्रायेण अनुकूलो ब्राह्मणकुलस्य तदुपरिष्टात् योजनलक्षत्वयात् प्रदीयमान शनैश्चर एकैकस्मिन् राशौ 30 मासान् विलम्बमानः सर्वान् एव अनुपद्येति तावत् अणुवत्सरः प्रायेण हि सर्वेषाम् अशान्तिकरः तद उत्तरस्मात् ऋषय 11 लक्षयोजनान्तर उपलभ्यन्ते ये एव लोकानां समनुभावयन्तो भगवतो विष्णुर्यत्परमं पदं प्रदक्षिणं प्रक्रमन्ति। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां पंचमस्कन्धे ज्योतिचक्रवर्णे 12विंशोऽध्यायः श्री हरे नमः श्री हरे नमः गोपिका जीवन गोविंद गोविंद। अद त्रयोविंशोऽध्यायः श्रीसुवाच अदस्मात् श्रीसुकोवाच अदस्मात् वरदस्त्रयोदश लक्षयोजनान्तरतो यत् विष्णुः परमं पदम् अभिवदन्ति यत्र महाबाहवदो ध्रुव औदानवादिर् अग्निनेत्रेण प्रजापतिना कश्यपेन धर्मेण च समकालयुग्भिः सबहुमानं दक्षिणतः क्रियमाणः इदानीम् अभिः कल्पजीविनाम् आजीव्य उपास्ते तस्यैः अनुभव उपवर्णितः। सखि सर्वेषां ज्योतिर्गणानां ग्रहनक्षत्रादीनाम् अनिमिषेण अव्यक्तरभसा भगवता पारणः प्राप्यमानानां स्थानं दिवापस्तम्भ ईश्वरेण विहित शाश्वत अवभासते। यदा मेढस्तम्भः आक्रमणवशवः संयोजिताभिस्त्रिभिः सवर्णिर्यथा स्थानः मण्डलानि चरन्त्येवं भगणः रुरहादिय एतस्मिन् अन्तर्बहिर्योगेन कालचक्र आयोजित ध्रुवम् एव अवलम्ब्य वायुनोदीर्यमाणा आगल्पान्तं परिचङ्क्रमन्ति नभसि तथा मेघः सेनादयः वायुवशः कर्मसारथयः परिवर्तन्ते। एवं ज्योतिर्गणः प्रकृतिपुरुषसंयोगः अनुगृहीताः कर्मनिर्मितकथयः भुवि न वदन्ति। केषणे तज्ज्योतिरनीकं शिशुवारसंस्थानेन भगवतः वासुदेवस्य योगधारणया मनो वर्णयन्ति। यस्य पुञ्चाग्रे अवाक् शिरसः कुण्डलीभूतदेहस्य ध्रुव उपकल्पितस्तस्य लाङ्गुलिः प्रजापतिरग्निरुद्रो धर्मैः पृच्छमूले
दादा विदादा च कथ्याम सप्तऋषिः तस्य दक्षिणभक्तकुण्डली भूतशरीरस्य यान् उदगयनानि दक्षिणपार्श्वे तु नक्षत्रान् उपकल्पयन्ति दक्षिणायनानि तु सव्ययता शिशुमारस्य कुण्डलाभोः सन्निवेशस्य पार्श्वयोरुभयोर् अव्यवयवाः समसंख्या भवन्ति पृष्ठे त्वजवीति आकाशगंगा चोत्रतः पुनर्वसुपुष्यौ दक्षिणवामयो शून्यत आत्रश्लेषश्च दक्षिणवामयोः पश्चिमयो पादुः अभिजित् उत्तराषाढे दक्षिणवामयोर्नासिकयोर् यथा संख्यम श्रवण पूर्वाषाढे दक्षिणवामयोर् लोचनयोर्धनिष्ठ बूणं च दक्षिणवामयोः कर्णयोर् महादिन्यष्ट नक्षत्राणि दक्षिणायनानि वामपार्श्वभङ्गृषु युञ्चेत तदैव मृगशीर्षादीन्य उदगयनानि दक्षिणपार्श्वभङ्गृषु प्रादिलोम्येन प्रयुञ्चेतः सदभिषाश्चेष्टे स्कन्धयोर् दक्षिणवामयोर्न्यसेत् उत्तराहणावगस्ति अदराहणो यमो मुगेशो शाङ्गारकः शनैश्चर उपस्थे बृहस्पतिः कगुदिः कक्षश्चादित्यः ह्रतिः नारायणो मनसि चन्द्रो नाभ्याम् उसना स्तनयो अस्मिनव बुधः प्राणापाणयो राहुर्फलेः केतवः सर्वाङ्गेषु रोमसु सर्वे दारागणः केतुतहैव भगवतो विष्णुः सर्वदेवतामयं रूपमहरः सन्ध्यायां प्रयदो वाक्यदो निरीक्षमाणः उपदिष्टेद नमः ज्योतिर्लोकाय कालायनाय अनिमिषं पदये महापुरुषाय अविधिमहीदि सहर्षदारामयम् आदिदैविकं पापापहं मन्त्रकृतं त्रिकालं नमस्कृत स्मर्दो वा त्रिकालं नश्चित् तत्कार्यम् आशु पापम् इत्यस्य श्रीमद् रामायणे इत्यस्य इति श्रीमद्भागवते महापुरुषे इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां पञ्चमस्कन्धे शिशुमालसंस्थानवर्णनं नाम त्रयोविंशाध्यायः श्रीहरिणमः गोपिका जीवनस्मरणं गोविन्द गोविन्द चतुर्विंशाध्यायः श्रीवाच अधस्तात् सवितुर्योजनायुधे स्वरूपाणो नक्षत्रवच्चरदित्येके यो असो अमरत्वं गृहत्वं चालपदः भगवत् अनुकम्पयः स्वयम् असुरावसत् सैमिकेयः अदर्शस्तस्य तवः धर्मः कर्मणि चोपरिष्टात् वक्ष्यामः यदस्य तरुणमण्डलं तत्पथस्थ तत्विस्तरतो योजनायुधम् आचक्षते द्वादशसहस्रम सोमस्यां त्रयोदशमसहस्रम राहुर्यः पर्वणिः तत् व्यवधान तत् वैराणवन्तः सूर्याचन्द्रमसौ अभितापति तं संयो उभयत्रापि भगवता रक्षणाय प्रयुक्तं सुदर्शनं नाम भागवतं दहितमस्त्रं तद्देशः दुर्भिषिकं मुहुः परिवर्तमानम् अप्यवस्थितः मुहूर्तम् उद्विजमाण चकित तदिह आरादेव निवर्तते तत्तुपदागमिति वदन्ति लोकाः अथ अधस्तात् सिद्धचारण विद्याधरणं सदनानि तावन्मात्र एव अथ अधस्तात् यक्षरक्षं च वेदबोधगणानां विहाराजरमन्तरिक्षं यावत् वायु प्रवादि यावन्मेधः उपलभ्यन्ते अथ अधस्तात् चादयोजनान्तर यजं पृथिवीः यावत् हंस वास असस्त्येन सुवर्णादय पदत्रिप्रवरः उत्पतन्ति इति अपोवर्णितं भूमिर् यदा सन्निवेशावस्थानम् अवनेर् अप्यधस्तात् सप्तपविरः यैकशो योजना युगान्तरेण अयम् अविस्तारेण अवक्तः अतलं वितलं सुतलं तदातलं योजनायुधान् अन्तरेणायाम् अविस्तरेण उपक्लुप्ता अतलं वितलं सुतलं तदातलं महातलं दशातलं पातालं विधि एदेशैः परस्वर्गश
स्वर्गात् अत्यधिकं कामभोगैश्वर्यानन्दं विभूतिभिः सुसमृद्धः भवनो उद्यानक्रीडविहारेषु दैत्यदानवगात्रवय्या सद्यः प्रमुदिता अणुरक्तकलत्रापत्य बन्धुसुहृत् अणुचरा गृहपदय ईश्वरात् अप्रतिहता काम माया विनोदा विनिवसन्ति येषु महाराज मयेन माया विनः विनिर्मिताः पुरा नानामणि प्रबलप्रवेग विरचित विचित्रभवन प्राहार गोबर सभा चैत्य चत्वार यदनाः दिभिर्नाः सुरं वेदन पारापद सुखसारिका अकीर्ण कृत्रिम भूमिभिर्विवरेश्वर बृहोत्तमैः समलङ्कृत चकासदी उद्यानानि चादितरम मणियन्त्रियानन्तिभिः कुसुम बल तबक सबक केसलय वण दरुचिरं विडबीनां पदाङ्गालिङ्गितानां श्रीभिः स विधनविविधविहङ्गम जलाशयानाम् अमलजलं पूर्णम दशकुलोल्लङ्घन शिविद नीरनीरज कुमुदकुवलय अक्लार नीलोद्बललोहित शतवत्तादिवनेषु तदनिषेध नानामेघ विहार कुलमधुरं विविध स्वनादिभिर् इन्द्रियोत्सवैर् अमरलोकश्रिय अधिशयितानि श्रियम् अधिशयितानि यत्र हवावन भयम् अहोरात्रादिभिः कालविभागैर् उपलक्ष्यते यत्र हि महाहि प्रवर शिरोमणय सर्वं तम प्रबादन्ते नवाहेदेश वसतम दिव औषधि रसायन अन्नबाणस्नानादिभिरादयो व्याधियो बलिबलिद जरादयश्च दैववैवर्ण्यौदौर्गन्त्यस्पेद क्लमक्लानिरिति वयो अवस्थाश्च भवन्ति न हि तेषां कल्याणं प्रभवन्ति पुनश्चन मृत्युर्विना भगवद्देजसचक्रापदेशात् यस्मिन् प्रविष्टेः असलवधो नाम प्रायः पुंसवनानि वया देव श्रवन्ति पतन्ति च अथा तदेह मयवत् असुरो मलः निवसति येन वा इह पृष्टः षण्णवतिर्माया काञ्चनात्यपि माया विनः धारयन्ति यस्य च जृम्भमाणस्य मुखदस्त्रय श्रीगणः उदपत्यन्तस्वैरिण्यः कामिन्य पुंसल्य इति या वै विलायनं प्रविष्टं पुरुषं रसेनः हाडवाक्येन साधयित्वा स्वविलास अवलोकान् अनुराग स्मित संलापो उपगूहणादिभिः स्वैरं किल रमयन्ति यस्मिन् युवयुक्ते पुरुष ईश्वरो अहं सिद्धो अहम् इत्यायुधमहागजं फलम् आत्मानम् अभिमन्यमान कत्तते वदन्ति इव तद अधस्तात् वितले हरो भगवान् हाडकेश्वरः स्वपार्षदभूतगणावृतः प्रजापति सर्गो ब्रह्मणाय उपपमन्य सह मिथुनीभूत आस्ते यतः प्रवृत्तः सरित्प्रवरः अडगि नाम पवायोर्वीर्येण यत्र चित्रबाणुरमादरिष्पणः समित्यमान ओजसा पिबतिः तन्निष्ट्योतम आडगाख्यम सवर्णभूषणेन असुरेन्द्र अपरेदेषु पुरुषा सह पुरुषीभिर्धारयन्ति तदा अधस्तात् सदृहे उदारश्रवः पुण्यश्लोको विरोचनात्मजो बलिर्भगवदा महेन्द्रस्य प्रियं चिकीर्षमाणेन अदिदेत् सप्तकायुः भूत्वः पडुवामणरूपेणः पराक्षिप्तलोकत्रयो भगवत् अनुकम्पयैव पुनःप्रवेशित इन्द्रादिषु अविद्यमानः सुसंवृत्तया श्रिया अभिजुष्टः स्वधर्मेण आराध्यंस्तमेव भगवन्तम् आराधनीयम् अपगत सात्वस अस्ते अधुनापि नो एवैदत्र साक्षात्कारः भूमिदानस्य यत्र भगवत्यशेषः जीवनिकायानम जीवबोधात्मबोधे परमात्मने वासुदेवे तीर्थतमे तत्र पात्र उपन्नेः परया शक्तया परमादर समाहितमनसा संप्रतिपादितस्य साक्षात् अभवर्गद्वारस्य यत् बलिनिलयैश्वर्यं तस्य भावः
श्रुतपतनप्रस्खलनादिषु विवशः सकुलनामाभिगृह्णन् पुरुषः कर्मबन्धनमञ्जसः वितनोति यस्य हैवः प्रतिपादनं मुमुक्षवो अन्यदैवो उपलभ्यन्ते तद्भक्तानाम् आत्मपदम सर्वेषाम् आत्मन्यात्मद आत्मदयैव नभिः भगवान् नूनम् आमुष्य अणुचक्राः यतद पुनरात्मानं स्मृतिपोषणं मायामय बहेश्वर्यम् एवादनुतेति यत्तद् भगवतान् अनधिगतान् उपायेन याञ्छन् छलेन अपहृत स्वशरीर अवशेषित लोहत्रयो वर्णपाशैश्च सम्प्रतिमुक्तो गिरितज्ञं चापवित्त इति होवाच नूनं वदायं भगवान् अत्यशन् यष्णादुहिगो असौ इन्द्रो तस्य सचिवः मन्त्राय वृत एकान्ततो बृहस्पतिः तम् अधिहाय स्वयं उपेन्द्रेण आत्मानम् अयाचतात्मनश्च आशिषो न एव दत्तास्त्यमदि बृहस्पतिस्तम् अधिहाय स्वयं उपेन्द्रेण आत्मानम् अयाचत आत्मनश्च आशिषो न एव दास्यम् अधिगम्भीरवयसः कालस्य मन्वन्तरपरिवृत्तं क्रियलोकत्रयमिदं यस्यान् उदास्यम् एवास्मत् पितामहः किल बभ्रे नदु स्वपितृयं यदुदाकुतो भयं पदं दीयमानं भगवदपरमिति भगवतो वदते खलु स्वपितरि तस्य महानुभाव अस्य अणुपदम् अमृजितकषाय क्व वास्मत्विदः परिहीन भगवदनुग्रह उपजिगमिषदिति तस्यानुचरितम् उपरिष्टात् विस्तरिष्यते यस्य भगवान् स्वयम् अखिलजगत् गुरुनारायणद्वारि पदापाणिरवतिष्ठते रजजनानुकम्पितहृदयो येनाङ्गुष्ठेन पदा दशकन्धरो योजनायुधायुधं दिक्कृतिक उच्चारितः ततो अधस्तात् तलातले मयो नाम दानवेन्द्र त्रिपुराधिपतिर् भगवत पुरारिणा त्रिलोकीशम चिकीर्षणः निर्दग्धस्य स्वपुरत्रयस्य तत् प्रसादल्लब्धपदो मायाविनामाचार्यो महादेवेन परिरक्षितो विगतसुदर्शनवयो महीयते तदा अधस्तान् महादले कात्रवेयानां सर्वाणां नैगशरसं श्रोतावसो नाम गणः बहुकतक्षक कालीय सुषेणादि प्रधान महाभोगवन्त पदत्रिराजाधिपतिः पुरुषवाहत् अनवरदम् उद्विजमानाः स्वखलत्रापत्य सुहृत् कुटुम्बसङ्ख्येन क्वचित् प्रमत्ता विहरन्ति तदा अधस्तात् रसादले दैत्ययः दानवः पणयो नाम निवादकवचः कालेय हिरण्यपुरवासिन इति विबुधप्रत्यनीका उत्पत्त्यः महोजसो महासाहसिनो भगवत सकललोकानुभावस्य हरिरेव तेजसा प्रतिहतबलाबलेव विलेशय इव वसन्ति ये वै सरमयेन्द्रदुत्या वाग्भिर्मन्त्रवर्णाभिरिन्द्रात् बिभ्यति तद अधस्तात् पादले नागलोकपदयो वासुकि प्रमुखः संघकुलिग महासंघ स्वेदधनञ्जय धृतराष्ट्र संघचूड कंबलास्पदर देवदत्तादयो महाभोगिनो महावर्ष निवसन्ति येषां हवै पंचसप्तदश शतसहस्रशिष्याणां वनासु विरचिता महामणियो रोचिष्णवः पादाले विवरद्युमिरनिगरं स्वरोचिषा वितमन्ति इति श्रीमद्भागवते महापुराणे पारमहंस संहितायां पंचमस्कन्धे राह्वादिस्थिति बलस्वर्गं मर्यादा निरूपणं नाम चतुर्विंशोऽध्यायः। श्री हरे नमः शरणः गोपिका जीवनस्मरण गोविंद गोविंद। अथ पंचविंशोऽध्यायः। श्रीसुवाच तस्य मूलदेशे 30 योजनसहस्रान्तर आस्तेः या वै कलः भगवतस्तामसि समाख्यातानन्त इति सात्वदीयाः द्रष्टुदृष्ट्ययोः सङ्घर्षण महिम् इत्यपि मानरक्षणं यम सङ्घर्षणम्
आचक्षते यस्यदं श्रुतिमण्डलं भगवतः अनन्तमूर्तेः सहस्रशिरस एकस्मिन् एव शीर्षाणि क्रियमाणं चेत्तात् एव लक्ष्यते यस्य हवा इदं कालिनोपसं जिहीर्षदो अमर्ष विरचित रुचिरः प्रमत् प्रवर् सांघर्षणो नाम रुद्रः एकादशव्यूहस त्र्यक्षस्त्रीशिखम शूलम् उत्तम्बयन् उदतिष्ठत् यस्याङ्घ्रि कमलयुगल अरुण विशद नखमणि षण्ड मण्डलेषु वहि पतय सह सात्वदर्शवैर् योगेनापनमन्त स्ववदनानि परिस्फुरत् कुण्डलप्रभामण्डित कण्ठस्थलान् अतिमनोहराणि प्रमुदितमनस खलु विलोकयन्ति यस्यैव हि नागराजकुमार्य आशिष आशासानाश्चार्भङ्गवलयं विलसित विशद विपुल धवल सुभग रुचिरभुज रजस्तम्भेषु अहुरुचन्दन कुङ्कुम पंगा अनुलेपेनाव लिम्बमानस तत् अविमर्शनोन्मदित हृदय आवेश रुचिर ललित स्मित तत् अनुरागमदं मुदित मद विगुर्नित अरुण करुण अवलोकनयन वदनारविन्दं सव्रीडं किल विलोकयन्ति स एव भगवान् अनंत गुणार्णव आदिदेव उपसंहृतां मर्षरोषवेगो लोकानां स्वस्ति आस्ते जायमानः सुरसुरोरघ सिद्धगन्धर्व विद्याधर मुनिगणैः अनवरत मदमुदित विकृत विह्वलोचन सुललित मुखरिका मृदेन आप्यायमानः स पार्षद विबुधपदिन् अपरिमलानं राग नवतुलसिका मोदं मत्वासवेन मात्यन मधुकर राधं मधुरगीत श्रियम वैजयन्तं स्वाम वनमालम नीलवासा एककुण्टलो हलकगुदि कृत सुभग सुन्दर भुजो भगवान् माहेन्द्रो वारणेन्द्र एव काञ्चनीं कक्षाम् उदारलीलो विवर्ति येष एवम् अनुसृतः ध्यायमानो मुमुक्षुणाम् अनादिकाल कर्म वासना कृदितम् अविद्यामयम हृदय ग्रन्थिम सत्वरजस्तमोमयम् अन्तर्हृदयं गत आशु निर्पिणत्ति तस्यानुभावन् भगवान् स्वयं भुवो नारद सह तुम्बुरुना सभायां ब्रह्मण संश्लोकयामास उत्पत्तिस्थितिलय हेतवो अस्कल्पः सत्त्वात्या प्रकृतिगुणा यदीक्षया आसन् यत्रवं धूम अकृतम् यदेकमात्मन् नानादात् कथं हवा यद् पश्यवत्म मूर्तिं न कुरु कृपया पभार सत्त्वं संसत्त्वं सदसदिदं विपादि यत्र यल्लीलं मृगपतिर् आददे अणवद्याम् आदातुं स्वजनम् अनांस्य उदारविद्यः यन्नाम श्रुतमनुकीर्तयेत् अहस्मात् आर्तो वा यदि पतित प्रलम्बमान् यन्नाम श्रुतम् अनुकीर्तयेत् एकस्मात् यन्नाम श्रुतम् अनुकीर्तयेत् अकस्मात् आर्तो वा यदि पतित प्रलम्बनात्वा अन्त्यंह सपदि नृणाम् अशेषमन्यमकं शेषात् भगवद आश्रयन् मुमुक्षुः मूर्त्यन् अर्पितम् अनुपत् सहस्रमूर्त्ना भूगोलं स गिरि सरित् समुद्र सत्त्वम् अनन्त्यात् अनिमितं विक्रमस्य भुम्नको वीर्यान् अधिगण येत् सहस्रजिह्वः एवं प्रभाव भगवान् अनन्तः दुरन्त विद्योर् गुणानुभावः मूले रसायः स्थित आत्मतन्त्रो यो लीलयः क्ष्मां स्ततिये विभक्तिं यदा ह्येवः नृभिरुपगन्तव्या कथयोः यदा कर्म विनिर्मितः यदोपदेशम् अनुवर्णितः कामान् कामयमानिः यदा बधिर्हि राजन्यपुंसः प्रवृत्तिलक्षणस्य धर्मस्य विभागतय उच्चावच यशतृषा यदा प्रश्नम व्याशक्ये
किमन्यत् कथयाम इति इति श्रीमद्भागवते महापुराणे पारमहंस संहितायां पंचमस्कन्धे बहुविवर इत्युपवर्णनं नाम पंचविंशोऽध्यायः। श्रीहरिनमः श्रीहरये नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द। अधषट्विंशोऽध्यायः। राजोवाच महर्षि एतत् वैचित्र्यं लोकस्य कथमिति। ऋषिर्वाच त्रिगुणात्वात् कर्तुः सत्यः कर्मगतयः पृथक्विधा सर्व एव सर्वस्य तारतम्येन भवन्ति। अदेदानीं प्रतिष्ठित्य लक्षणस्य आधर्मस्य तदैव कर्तुः सत्तायाः वैषदृश्यात् कर्मफलं विषदृशं भवति या क्षणत्यावित्यया यतकामानं तत् परिणामरक्षणा श्रुतय सहस्रश प्रवृत्तास्तासां प्राचुर्येण अनुवर्णयिष्यामः। राजोवाच नरका नाम भगवन् किं देशविशेष अथवा बहिस्त्रिलोक्य आहुस्वित् अन्तराल इति। ऋषिर्वाच अन्तराल एव त्रिजगत्यास्तु दिशि दक्षिणस्याम् अधस्तात् भूमिरुपरिष्टाच्च दक्षिणस्याम् अधस्तात् भूमिरुपरिष्टाश्च जलात्यस्याम् अग्निष्वात्तादयः पितृगणादिशि स्वाणमगोत्राणम परमेण समाधिना सत्य एवाशिष आशासाना निवसन्ति। यत्र भाव भगवान् पितृराजः वैवस्वतः स्वविषयं प्राविदेषु स्वपुरुषे जन्तुषु सम्परेदेषु यदा कर्मावत्यं दोषम् एवान् उल्लङ्घितं भगवच्चासनः सकणो तमं धारयति तत्र हैकमनरकान् एकविंशतिं गणयन्ति अधो दांस्तेः राजन्नामरूपं लक्षणः अनुक्रमिष्यामस्तामिश्रो अन्धतामिश्रो रौरवः महारौरव कुम्भिभाग कालसूत्रम् असिपत्रवणं सोगरमुखम् अंधकोपः कृमिभोजन संदं तप्तसोमी वज्रकण्टक शाल्मली वैतरणी ओयद प्राणरोधो विशसनं लालापक्षः सारमेयात् अणविवीचि रयपणम् इति किञ्च क्षारकत्तमो रक्षोगणभोजनः सोलप्रदः तन्तसुख अवडनिरोधन पर्यावर्तन सूचिमुख इत्यष्टाविंशति नरकाः विविधयातना भूमयः। तत्र यस्तः परिवृत्तावत्य कलत्राणि अपहरति सहि कालपाशवत्तः यमपुरुषैरधिभयानकैस्तामिष्ठे नरके बलान् निवात्यते। उदबाणदण्ड यात्यमान जंतर यथा कस्मलम आसादित एकदेवः मूर्छाम् उपयाति तामिश्रप्राये एव अन्ततामिश्रे यस्तुः पंच यथा पुरुषम दारादीन् उपयुङ्क्ते यत्र शरीरे निवात्यमानो यातनास्तु वेदनयः नष्टमतिर्नष्टदृष्टिश्च भवति यतः वनस्पतिर्दृश्यमान मूलस्तस्मात् अन्ततामिश्रं तम उपदिशन्ति यस्तु भवः एतद् अहमिति ममेदमिति भूतद्रोहेण केवलं यस्तिकवा एतत् अहम् इति ममेदमिति भूतद्रोहेण केवलं स्वकुटुम्बम् एवानुदिनं प्रपुष्णाति तदिह विहाय स्वयं एव तदशुभेन गौरवे निवदति यत्तिकव यदि वा अमुना विहिंसिता परत्र यमयातनाम् उपगतं त एव रुरवो भूत्वा तथा तमेव विहिंसन्ति तस्मात् रौरवम् इत्याहुः। रुरुदिति सर्वात् अधिक्रूरः सत्त्वस्यापदेशः। एवमेव महारौरवो यत्र निबदितं पुरुषं क्रव्यादा नाम रुरवरस्तं ग्रव्यनः घातयन्ति यः केवलं देहम्बरः यस्तेह वा उग्रपशुन् पक्षिणो वा प्राणदः उपरन्ति यदि तम् अवगरणं पुरुषादिरभिगर्हितम् अमुत्र यमा अनुचरः कुम्भिबाहे तप्ततैले उपरन्तयन्ति यत्रिह पितृविप्र ब्रह्मतृक्स कालसूत्रसंख्यके नरके ऐदयोजन परिमण्डले ताम्रमये तप्तकले उपर्यतस्ताद् अर्काभ्याम् अधितप्यमाणे अभिनिवेशितः श्रुतपिपासाभ्यां च दह्यमाण अन्तर्बहिर्शरीर आस्ते शेधे चेष्टते अवतिष्ठते परितावधि च यावन्ति अशुरोमाणि तावत् वर्षसहस्राणि यस्तु यः निजवेद पदात् अनावत्य अपगतः पाखण्डं चोपगतस्य तम्
अशिपत्रवणं प्रवेश्य कषयः प्रहरन्ति तत्र आसावितस्तदो धावमान उपयदो दारसे तालवनासी पत्रे चित्यमान सर्वांगो हा हदो अस्मीति फलमया वेदनया मूर्छित पदे पदे विवदति स्वधर्मः पाखण्डानुगतम फलं भुङ्क्ते यस्तिह वै राजा राजपुरुष वा अदन्ते दण्डम प्रणयति ब्राह्मणे वा शरीरदण्डम स पापियन्नरके अमुत्र सुकरमुखे निबदति तत्रादिबलिर् विनिष्पिष्यमाणा अवयवो यदि वेहेक्षु गण्ड आत्मस्वरेण स्मरणयन् क्वचिन् मूर्छितः कस्मलम् उपगतः यदि वेहा दृष्टदोष उपवृत्तः यस्ति वै बोधानम् ईश्वरो उपकल्पित वृत्तीनाम् अविविक्त परव्यादानां स्वयं पुरुषो उपकल्पितं वृत्ति विविक्त परव्यदो यथाम् आचरति स परत्रान्तकोपे तत् अभिद्रोहेण निबदति तत्र हासव तैर्जन्तुभिः पशु मृग पक्षि सरित् शुभैर् मशकयुगामत् कृण मशकयुगामत् गुण पक्षिकादिभिर्ये एके चापि तृप्तास्तिः सर्वतः अविदृश्यमाणस्तमसि विहितनिद्रा निवृत्तिः अलप्तावस्थान परिक्रामति यथा शरीरे जीवः तस्तेह असंविभज्य अश्नादि यत्किञ्चनो उपनदं अनिर्मित पञ्चयज्ञः वायस संस्तुत स परत्र कृमिभोजनः नरकादमिः निबदति तत्र शतसहस्रयोजनः कृमिकुण्डे कृमिबोधस्वयं कृमिभिर्येव वक्ष्यमाणः कृमिभोजनः यावत् तदप्रहृदास्दो अनिर्वेशमात्मानं यादयते यस्तेयनः स्मरात्मः हिरण्यरत्नादिनिः ब्राह्मणस्य अवहरत्यान्यस्य बाणापतिः पुरुषस्तममुत्र राजन् यमपुरुष अयस्मयर अक्तिपिण्डैः सन्तंशैस्त्वचि निष्कुशन्ति यस्त्रिहवः अहं श्रियम् अहं वा पुरुषं योषित्य अभिगच्छति तावमुत्र कषया ताडयन्तः दिग्मया सूर्म्या लोहमय्या पुरुषम् आलिङ्गयन्ति स्वयं च पुरुषरूपया सूर्म्या यस्त्रिहवैः सर्व अभिगमस्तममुत्र हरिः वर्तमानं वज्रकण्डक शाल्मलिम् आरोप्य निष्कर्षन्ति यद्रिहवै राजन्य राजपुरुष वा अभागण्ड धर्मसेतन् विन्दन्ति ते सम्परेत्य वैतरिण्यं निपतन्ति भिन्नमर्यादास्तस्यां तर्य परिहाभूतायाम् अत्यां यादो गणे इतस्ततः पक्ष्यमाण आत्मना न वेज्य आत्मानश्चासुभिर्लक्ष्यमाणः स्वागेन कर्मभागम् अनुस्मरन्तु यन्मत्प्रपोद शोणितकेश नः अस्तिमेदो मांसवसा वाहिन्याम् उपतप्यन्ते यद्विहवैः कुशलीपदयोः नष्टशौच आचार नियमस्त्यक्तलज्जाः पशुचर्यामचरन्ति ते चापि प्रेत्यः पूय यन्मत्र श्लेष्म मलापूर्णार्णवे निपतन्ति तदेव आदिविवत्सीत अश्नन्ति यद्विहवैः स्वगर्तपदयो ब्राह्मणादयोः मृगया विहार आदित्यच्च मृगान् यक्तन्ति ताडभिः सम्परेतन् लक्ष्यबोधान् यमपुरुषा यशभिर्विद्यन्ति यत्रिहवैः ताम्बिका तम्बयज्ञेषु पशुन् विषसन्ति दानं वस्मिन् लोके वैशसे नरके पतितान् नरीयपतियो यादयित्वः विशसन्ति यस्त्रिहवैः सवर्णां भाज्यं तजोरेदः पाययदिः काममोहितस्तं पापकृतम् अमुत्र वेदकुल्यायां पापयित्वा रेदः सम्भाययन्ति यत्रिहवैः दस्यवः अग्नितः गरदग्रामान् सात्तान् वा विलुम्पन्ति राजानो राजबलः वा तांश्चाभिः प्रेत्य यमदूत वज्रदंष्ट श्वानः सप्तशतानि विंशतिश्च सर्वशं खादन्ति यस्त्रिहवा धृतं वदति साक्ष्ये द्रव्यविनिमये दाने वा कथञ्चित् वै प्रेत्यः नरके अभिचिमत्याद अदर्शरः निरवकाशे योजनसदस्यात्
गिरिमुत्तः संवाच्यते तत्र जलमिव स्थलम् अस्मपृष्ठम् अवभासते तदवीचिम् अतिरसो यस्यद्यमान शरीरो न प्रियमाणः तदारोपितो निबदति यस्य वै विप्रोह राजन्यो वैश्यवः सोमवेद तत्कलत्रं वा सरमभृतस्थः विवा विपदिः प्रमादस्तेषां निरयं निदानं वरसे यदा पदा आक्रम्यास्यः वक्ष्णिनः प्रवमाणः काष्ठाय समशिञ्चन्ति अदच अस्ति वः आत्मसंभावनेन स्वयम् अदमो जन्मदवो विद्याचारवर्णाश्रमपदो वरीयसो न बहुमन्येन स मृतक एव कृत्वा क्षारगतमे नरिः अवाक्षिरा निवादितो तुरन्तयातना ह्यश्नुते यत् वै पुरुषः पुरुषमेधेन यजन्ति पयाश्चः स्त्रियो नृपशुन्न खादन्ति तांस्थिते पशव इव निखलः यमसदनः याति किन्तु रक्षोगणाः सौनिका इव स्वदिनावादाय सृक् पिबन्ति नृत्यन्ति च गायन्ति न हृष्यमाण यतेह पुरुषादाः यत् वा अनागस अरण्यग्रामे वा वैशम्भकैर उपविशम्भय्य विजयविषुन् 16 प्रोदान् क्रीडनकतया यादयन्ति ते अभिच्छेद्य यमयातनासु शूलादिषु प्रोतात्मानः शत्रुभ्यां चाभिहता कङ्गवडादिभिः छेदस् तदस्तिग्मदुण्डैर् आहन्यमाना आत्मा शमनं स्मरन्ति यत् वैः बोधान् उत्तेजयन्ति नरा उल्पणस्वभाव यथा तन्दशोगास्ते अभिप्रेत्य नरहे तन्दशोगाख्ये निबदन्ति यत्र नृभः तन्दशोगः पञ्चमुखः सप्तमुखः उपसत्य प्रसन्ति यथा विलेशयान् यत् वा अन्दावडगु शूलगुहादिषु बोधानि निरुन्धन्ति तथा मुत्रः देषु एव उपवेश्य सगरेणः भक्षिणा धूमेन निरुन्धन्ति यस्ति वा अदिदीन् अप्यागतन् वा गृहपतिर् असकृत् उपगत मञ्जुर् तितक्षदिव पावेन चक्षुषा निरीक्षते तस्य चाभिनिरैः पावदृष्टेरक्षिणी वज्रदन्ता कृत्वा कङ्गकाः वडादय रसख्योरबलात् उत्पादयन्ति यस्ति वा आद्य अभिमतिर् अहङ्कृति दिर्यक् लक्षणः सर्वदा अभिविशङ्गी अर्थव्यय नाशचिन्तया परिशिष्य मानहृदय पदनो निर्विधिमणवगतो इवार्थम् अभिरक्षति स चाभिप्रेत्यः तदुत्पादनोत्कर्षण संरक्षण समलग्रह सूचिमुखे नरके निबदति यत्र गृहं पापपुरुषं धर्मराजपुरुष वायक एव सर्वदा अङ्गेषु सूत्रैः परिवयन्ति एवं विता नरः यमालैः सरन्ति शतशः सहस्रशस्तेषु सर्वेषु च सर्व एव अधर्मवर्तिनो ये केचिदिहोदिता अनुदिताश्च अवनिपदे पर्यायेन विशन्ति तथैव धर्मानुवर्तिन इतरत्र इहदु पुनर्भवेत् उभयशेषाभ्यां निविशन्ति निवृत्तिलक्षणमार्गम् आदावेव व्याख्यातः एतावान् एव अण्डकोशो यच्छतदशधा पुराणेषु विकल्पित उपगीयते यत्तद् भगवद्नारायणस्य साक्षान् महापुरुषस्य स्तविष्टमरूपम् आत्मा समात्मा मायागुणमयम् अणुवर्णितम् आत्मद पठति शृणोति श्रावयति स उपगेयं भगवद परमात्मनो अग्राह्यमपि श्रद्धा भक्तिविशुद्धं बुद्धिर्वेद श्रद्धास्थूलं तथा सूक्ष्मं रूपं भगवतो मयि श्रद्धास्थूलं तथा सूक्ष्मं रूपं भगवतो यदिः स्थूले निर्जितम् आत्मानं शने सूक्ष्मं धिया नयेदिति भूत्वैव वर्ष सरित् अत्रिनभ समुद्र पादल दिङ् नरकवाहन लोकसंस्था
ईदा मया दभत् बोधमेश्वरस्य स्थूलं बभुः सकलजीवनिकायताम्। इति श्रीमद्भागवते महापुराणे वैयासिकम् अष्टादशसहस्रं पारमहंस्यां संहितायां पञ्चमे स्कन्धे नरकानुवर्णनं नाम षट्त्रिंशोऽध्यायः। इति पञ्चमस्कन्धः समाप्तः। हरिः ओं तत्सत्। श्री हरे नमः श्री नमः श्री नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द गोविन्द। राम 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 राम।